विन्दवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रुत्यन्नमन्तां प्रतिदस्ततस्वजाध्यक्षेण प्रतनादयेम अमदेवाभिहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः मम अन्तरिक्षमरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवा द्रविणमायजन्तां मयि आशीरस्व मयि देवहूतिः दैव्या होतारामनिषन्तपूर्वेष्टास्याम तरुवासु वीराः मह्ययजन्तो मयानि हव्यापूतिः सत्यामनसो मे अस्तु हेनो मालिकाङ्गतमच्छाहं विश्वे देवासो अधिवोचतामि देवी ईश्वरर्वीरुणः प्रणोत विश्वे देवास इह वीरयध्वम् माहास्महि प्रजजामातनोभिर्मारकामद्विषते सोमराजन् अग्निर्मन्यं प्रतिमुदन् पुरस्ताददब्धो गोपाः परिमाहिनस्त्वं प्रत्यञ्जो यन्तु निवदत्पुनस्ते महिषान् चित्तं प्रबुधा विनेशतु धाराधातुर्णां भुवनस्य यस्पतिर्देवगो सवितारमभिमानिषाहम् इमं यज्ञमश्विनो बृहस्पतिर्देवाः पाञ्यजानो महिषः शर्म यगोस तस्मिन् हवे पुरुहूतः सनः प्रजायी हर्यश्वमृडयेन्द्रमानो दीर्षो मापरादाः येन सपत्नावते भवन्विन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्यामुपरिस्पृशं मोग्रञ्चेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनजिदश्वजिद्यः इमन्नो यज्ञं विहवेजुषस्वास्य कुर्मो हरिवो मे दिनं त्वा देवीं वाचवजनयन्त देवास्तां विश्वरूपां भगवो वदन्ति भानोन्द्रैकमोर्जन्तुहानादेवदुर्वाकस्मानुपस्तुतैतु अयं मुहूर्तः शुभमुहूर्तो अस्तु एतस्सु मुहूर्तकाले सूर्यादिनवानां ग्रहाणाम् अत्यन्तानुकूल्य शुभफलावाप्तिरस्तु शुभमस्तु महागणपति प्रसाद सिद्धिरस्तु अपवित्रः पवित्रो वा सर्वावस्थानगतो विवा स्मरेत् पुण्डरीकाक्षं समाज्ञाभ्यन्तरश्रुतिः पुण्डरीकाक्षाय नमः आशम्य केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षजाय नमः नारसिंहाय नमः श्रीराय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम् शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतेन्द्रियमो स्मरामि यत्र योगीश्वर कृष्णो यत्र पार्थो तदद्धरः तत्र श्रीविजयो भूतध्रुवाणि धर्मकर्मः स्मृते सकलकल्याणभाजने यत्र जायते पुरुषस्तवलं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदिस्थो भगवान् मङ्गलाय नमः हरिः लाभस्तेषां जयस्तेषां सुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते श्री लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः शशिपुरन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो वेदविद्भ्यो नमो नमः अयं मुहूर्तः सुमुहूर्तो अस्तु अयं मुहूर्तः शुभमुहूर्तो अस्तु उत्तिष्ठन्तु भूतविशाखाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्मसमारभे प्राणानायम्य ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम भोज्योतिरसोमृतं ब्रह्म भूर्भुवस्सु वरोम् అందరూ నమస్కారం చేసుకుని నమామి అనుకోండి. ఉపాతదర్శయ ద్వారా శ్రీ పరమేశ్వరం దిష్టి శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణురాజ్ఞేయ ప్రవర్తమానస్యాద్య బ్రహ్మణః ద్వితీయవరాధ్యేశ్వరవరాహగతే వస్తుమందరే కలిగే ప్రథమవాదే జంబూద్వీపే భారతవర్షేఖరఖండే వీరో దక్షిణదిగ్భాగే శ్రీశైలస్య वायव्य प्रदेशे कृष्णा गोदावरीयोर मध्य देशे समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमाणेन श्री प्रभवादि षष्टि संवत्सराणां मध्ये स्वस्ति श्री क्रोधनाम संवत्सरे दक्षिणायने वर्ष ऋतौ भाद्रपदमासे शुक्लपक्षे त्रयोदश्यां इन्दुवासरे धनिष्ठा नक्षत्रे सुकर्मयोगे सहितरूपरि गतिचरण एवं गुणविशेषण विशिष्टायां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थम् श्रीमान गोत्रः मौनज सहोदरः मधुकरमादेस्य भूरिनादेस्य धारकमस्य भारद्वाज गोत्रस्य कृष्णराजनादेस्य भाष्मीनादेस्य धारकमस्य भारद्वाज गोत्रस्य सीतारामशर्मनादेस्य धारकमस्य कौशल गोत्रस्य सत्यसुब्रह्मण्यलंकारनादेस्य भगवानादेस्य धारकमस्य बालगोत्रस्य बालादेवप्रसादनादेस्य वाणीनादेस्य धारकमस्य काश्यप गोत्रस्य नामदेस्य जोली प्रभनादेस्य धारकमस्य मल्लेश्वर गोत्रस्य जयकुमारनादेस्य सुप्रीत नामदेस्य धारकमस्य हरधोत्रस्य धर्मोदनादेस्य विजयकुमारनादेस्य धारकमस्य भारद्वाजस्य हरिनारायण नामदेस्य हेमा नामदेस्य धारकमस्य कौण्डिन्यस्य शेखर नामदेस्य विजय नामदेस्य धारकमस्य गौरवस्य वेंकटभुजराज नामदेस्य रुक्मिणी नामदेस्य धारकमस्य धनगोत्रस्य सुरेश नामदेस्य पद्मावती नामदेस्य धारकमस्य काशवारोग्रहाकान्त नामदेस्य धारकमस्य प्रभागोत्रस्य मधुसूदन नामदेस्य सुनीत नामदेस्य धारकमस्य काशवारोग्रस्य हरिजय नामदेस्य वीणा नामदेस्य धारकमस्य कौशलगोत्रस्य इंद्रमहालक्ष्मी नामदेस्य धारकमस्य कौशलगोत्रस्य राघवेन्द्र नामदेस्य रमणी नामदेस्य धारकमस्य गोत्रस्य अक्षित वेंकट सुब्रह्मण्य रमेश नामदेस्य अपना नामदेस्य धारकमस्य त्रिसहस्रस्य नरसिंहराव नामदेस्य मासुंदर नामदेस्य धारकमस्य मुद्गोत्रस्य कृष्णमूर्ति नामदेस्य अभिप्रभा नामदेस्य धारकमस्य अष्टकसोत्रस्य सत्यनारायण नामदेस्य राधा नामदेस्य धारकमस्य कौण्डिन्यसोत्रस्य दानाकृष्ण नामदेस्य हेमंत नामदेस्य धारकमस्य देवसोत्रस्य हरिगोपाल शर्मा नामदेस्य राज्यलक्ष्मी नामदेस्य धारकमस्य भारद्वाज सहोदरस्य सत्यनारायण नामदेस्य उत्तम नामदेस्य धारकमस्य अपनागोत्रस्य श्रीमन्नारायण नामदेस्य श्रीदेव नामदेस्य धारकमस्य श्रीपुत्रस्य सत्यनारायण नामदेस्य राधा नामदेस्य धारकमस्य सुवर्ण सहोदरस्य ईरब्रह्म नामदेस्य हरदा नामदेस्य धारकमस्य देवसोत्रस्य सुजाता नामदेस्य धारकमस्य चंद्रगोत्रस्य राम नामदेस्य पद्मा नामदेस्य धारकमस्य वेंकटराम नामदेस्य पद्मा नामदेस्य धारकमस्य देवसोत्रस्य सत्यनारायण नामदेस्य राधा नामदेस्य धारकमस्य रामशोत्रस्य ज्योतिप्रसाद नामदेस्य पद्मा नामदेस्य धारकमस्य गणपतस्य सुरेश कुमार नामदेस्य धनी नामदेस्य धारकमस्य देवसोत्रस्य महेश सुंदर नामदेस्य श्रीजय नामदेस्य धारकमस्य गणपतस्य रुक्मिणी नामदेस्य धारकमस्य चंद्रोत्रस्य सुरेश नामदेस्य नामदेस्य धारकमस्य भारद्वाज गोत्रस्य मक्का नामदेस्य धारकमस्य गोत्रस्य राम नामदेस्य विजयलक्ष्मी नामदेस्य धारकमस्य भारद्वाज गोत्रस्य नारायण राव नामदेस्य गोत्र नामदेस्य धारकमस्य అందరూ నమస్కారం చేసుకుని మీకు మీరుగా మళ్ళీ ఈ గోత్రనామాలు మీ కుటుంబ సభ్యుల పేర్లు స్మరించుకోండి. श्रीमान गोत्रः नामधेयः धर्मपत्नी समेतः श्रीमतः गोत्रस्य नामधेयस्य धर्मपत्नी समेतस्य सह कुटुंबस्य सबान्धवस्य सपरिवारकस्य अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थम धर्मार्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम मनोवांछा फल सिद्ध्यर्थम इष्ट काम्यार्थ शुभ फल अवाप्ति अर्थम श्री वरसिद्धि विनायक स्वामी देवता संपूर्ण अनुग्रह सिद्ध्यर्थम लक्ष्मी गणपति उमा महेश्वर दासांजनेय देवालये संकल्पित वरसिद्धि विनायक नवरात्र दीक्षा महोत्सवेन सकल विध उपद्रव शांति द्वारा सकल मंगल अवाप्त्यर्थम श्री सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक देवता प्रीत्यर्थम सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक देवता दिव्य लीला कल्याण महोत्सव आख्यम
शुभकर्म करिष्यमानः तदंग शुद्ध्यर्थम वृद्ध्यर्थम शांत्यर्थम अभ्युदय अर्थंच महाजनैः सह स्वस्ति पुण्याः वाचनं करिष्यमानः आदौ निर्विघ्न परिसम अवाप्ति अर्थम श्री महागणपति पूजा अहम करिष्ये। स्फूर्तिగా స్వామివారికి నమస్కారం చేసుకోండి। महागणपति पूजा करिष्ये तदंगा कलशाराधनं करिष्ये कलशे गंध पुष्पाक्षतैरभ्यर्च्य कलशस्य मुखे विष्णुः कंठे रुद्रस्रमाश्रितः मूले दत्तस्थितो ब्रह्मा मध्ये मातर्गणः स्फुटः शोधसागरः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदोऽप्यथर्वणः अंगैः स्वरहितः सर्वे कलशानुसमाश्रिताः आकलशेषु धावति पवित्रे परिशिच्यते उक्तैर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वं भूतानि आप प्राणाव आप पदव आपो नमापो नमाप सम्राडापो विराडापस्वराडापश्चन्दाविष्यापो ज्योतिविष्यापो यजोविष्याप सत्यमाप सर्व देवतापो भूर्भुवस्वरापो गंगे जजमने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं कुरु आयान्तु श्री महागणपति पूजा सुन्दरक्षयकारकः कलशोदकेन देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य पूजा द्रव्याणि सर्वं च सम्प्रोक्ष्य ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पदा शृण्वन्नोदिभिस्सेदसादनं महागणपतिं साङ्गं सायं सवाहनं सशक्तिपत्नी पुत्रपरिवारसमेतं महागणपतिमावाहयामि स्थापयामि पूजयामि असुमीते पुनरस्मासचक्षुः प्राणमिहनो देहि भोगं लोकश्रियं सूर्यमुच्चरन् तममदे प्रलयाः स्वस्ति अमृतं वै प्राण अमृतमाप प्राणानि वैजनास्थानमुपपयते महागणाधिपतये नमः प्राणप्रतिष्ठापरसिद्धिरस्तु महागणाधिपतये नमः स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव यावत् पूजान्तं स्थिरासनं कुरु अथ ध्यानं विघ्नध्वान्तनिवारणीकरणनिर्विघ्नाटवीहव्यवाट् विघ्नव्यालकुलप्रवक्त गरुडो विघ्ने भवञ्जाननः विघ्नोत्तुङ्गगिरिप्रभेदनकली विघ्नाब्धिकुम्भोद्भवः विघ्नाघोघनप्रचण्डपवनो विघ्नेश्वरः पातुमः वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा महागणाधिपतये नमः ध्यायामि महागणाधिपतिम् आवाहयामि महागणाधिपतये नमः नवरत्नभेदहेम सिंहासनार्थं पुष्पं समर्पयामि महागणाधिपतये नमः आदयोः भाग्यं समर्पयामि महागणाधिपतये नमः हस्तयोलभ्यं समर्पयामि महागणाधिपतये नमः मुखे शुद्ध आचमनीयं समर्पयामि आपोहिष्ठामयो भवस्थानपूर्वे दधातनाम् अहेरणाय चक्षसे योगशबलमोनसस्तस्य भाजयते हनः सुषदेवमातरः तस्मा अरङ्गमामभो यस्य क्षयादिन्वथा आपो जनयदाचनः महागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि अभिवस्त्रासनाञ्जलिषाभिधेनोऽस्तुगणाः पूयमानाः हरिचन्द्राभर्तदेवोभिरण्याभ्यश्वान् रथिनो देवसोमा महागणाधिपतये नमः वस्त्रार्थं पुष्पाक्षतान् समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापते यत्सहजं पुरस्तारतु आयुष्यमङ्गल्यं प्रजमुञ्च शुभ्रयज्ञोपवीतं बलमस्तु तेजः महागणाधिपतये नमः यज्ञोपवीतार्थं पुष्पाक्षतान् समर्पयामि गन्धद्वारान्दुलाधृषान् नित्यपुष्टाङ्करीषणीम् ईश्वरीको सर्वभूतानां दामिहोपक्वजे श्रियं महागणाधिपतये नमः दिव्यपरिमलचन्दनं समर्पयामि आयनेते परायणे दूर्वारोहन्तु पुष्पिणीः तदाश्च पुण्डरीकानि समुद्रस्य गृहाजिवे महागणाधिपतये नमः अलङ्करणार्थमक्षतान् समर्पयामि अक्षतैः पुष्पैः पूजयामि ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम निजकर्णकाय नमः ओम लंबोदराय नमः ओम निकटाय नमः ओम विघ्नराजाय नमः ओम गणाधिपाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम कुमारगुरवे नमः श्री महागणाधिपतये नमः नानाविधपरिमल पत्रपुष्पाणि समर्पयामि धूपं वनस्पतिस्वकेतुर्येण नानागन्धैः सुगन्धितः आघ्रेय सर्वपद्यमानां धूपोऽयं प्रतिगृह्यताम् महागणाधिपतये नमः परिमल धूपमाघ्रापयामि
साध्यं दिवक्तसंयुक्तं बन्धिना योजितं वयं गृहानमङ्गलं दीपं त्रैलोक्यदिविरामः अस्या दीपं प्रयच्छामि देवाय परमात्मने राहिमाण्डरगाघोरा दिव्यज्योतिर्नमोऽस्तुते महागणाधिपतये नमः भावनया दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम् सत्यं वर्तेन परिचिन्तामि अमृतमस्तु अमृतोपस्तरणमसि महागणाधिपतये नमः अमृतं निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमसि उत्तरापोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि भूमिफले सकर्पूरे नागवल्लीदलेरितं सूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां महागणाधिपतये नमः ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि मङ्गलनीराजनम् ॐ सम्प्राजं च विराजं च विष्णुवीर्याचनामृते लक्ष्मीराक्षसविद्यानुक्रीडया मातरकोशव्याप्ति नन्दतश्रीरस्तु समस्तमङ्गलानि भवन्तु श्रीरस्तु नित्यमङ्गलानि भवन्तु महागणाधिपतये नमः आनन्दकर्पूरनीराजनं दर्शयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि नमस्करोमि गजानन भगवान् की जय ओम सुमुखश्चेकदन्तश्च कपिलोकजगन्नगः लम्बोदरश्च विकटो विघ्ननायो गणाधिपः धूमकेतुर्गणाध्यक्षः भालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशीशानामानि यः पठेत् शृणुयादपि विद्यारम्भे विरामे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् महागणाधिपतये नमः सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिप महागणाधिपतये नमः भावाय प्रदक्षिणनमस्कारं समर्पयामि छत्रमाचारयामि चामराभ्यामि दयामि नृत्यं दर्शयामि गीतं श्रावयामि वाद्यं घोषयामि आन्दोलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि समस्त राजोपचार देवोपचार भक्त्योपचार शक्तिपचार मंत्रोपचार यंत्रोपचार तंत्रोपचार सर्वोपचार पूजां समर्पयामि यस्य स्तुत्या च नामोक्ति तव पूजा क्रियादिषु योनं सम्पूर्णदायाति सत्यो वन्दे गणाधिपं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत्पूजितं मया देव परिपूर्णं तदस्तुते अनया ध्यानावाहनादियावच्छक्ति षोडशोपचार पूजया च भगवान् सर्वात्मकः महागणपतिस्तु प्रीतस्तु प्रसन्नो वरदो भवतु उत्तरेषु भगर्मण्य विघ्नमस्तु भवन्तु कुर्वन्तु उत्तरेषु भगर्मण्य विघ्नमस्तु सहस्रपरमादीजी शतमूला शताङ्कुरा सर्वगो हरतु मे पापं दूर्वादु स्वप्रणाशनि महागणपति प्रसाद सिद्धिरस्तु ओम यज्ञेन यज्ञम यजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः गणपतिं यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च गच्छ गच्छ सुरश्रेष्ठ स्वस्थानं परमेश्वर यत्र ब्रह्मादयो देव तत्र गच्छ सुरेश्वर महागणपतये नमः यथास्थानं प्रवेशयामि त्रिराचमेद आचम्य ओम स्वाहा ओम स्वाहा ओम स्वाहा विपरिमुज्या सगुरुपस्पृश्या यत्सव्यं पाणिं पादौ प्रोक्षति शिरश्चक्षुषि नासिके श्रोत्रे पूर्वोक्त एवं गणविशेषणविशिष्टायां शुभकृतो श्री परमेश्वर प्रीत्यर्थं संकल्पित श्री सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायक देवता दिव्यलीला कल्याण महोत्सवांगत्वेन गृहभूभाण्ड आत्मद्रव्य स्थल पदार्थ शरीर शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थं अभ्युदयार्थं च महाजनैः सह स्वस्ति पुण्याः वाचनं करिष्ये आकलशेष्विधिकर्षाभिमन्त्र्या आकलशे एषु धावदिष्येनो वरुणविदाहते अभिद्रो नाकलिक्रदतु इमं मे वरुणश्वभिहवमद्या च मृडया वामवस्युराचके प्राक्कलशे ॐ भूः वरुणमावाहयामि ॐ भुवः वरुणमावाहयामि ॐ सुवः वरुणमावाहयामि ॐ भूर्भुवस्सुवः वरुणमावाहयामि
वास्तोष्पते प्रतिजानी यस्मान् समावेशो अनमीवो भवानः यस्वे महे प्रतितन्नो दिशस्वशन्न येतद्युपदेशं चतुष्पदे दक्षिणकलशे ओम भूः वास्तुपुरुषमावाहयामि ओम भुवः वास्तुपुरुषमावाहयामि ओम स्वः वास्तुपुरुषमावाहयामि ओम भुवस्वः वास्तुपुरुषमावाहयामि ब्रह्मा देवानां पदवीकवीनां सर्वविप्राणां महिषामृगानां श्रीनामरुद्रानां वस्वतिजनवनानां स्वाम पवित्रमध्ये जले बन्धो उत्तरकलशे ओम भूः ब्रह्माणमावाहयामि ओम भुवः ब्रह्माणमावाहयामि ओम स्वः ब्रह्माणमावाहयामि ओम भूर्भुवस्वः ब्रह्माणमावाहयामि स्थापयामि पूजयामि वरुणादिकवशत्रय देवताय नमः सर्वोपचार पूजार्थे अक्षतां समर्पयामि सर्वेषां महाजनानां श्री महाविष्णुस्वरूपाणां ब्राह्मणानां सर्वत्र इमान्यासनानि सुखासनानि सर्वैर्दैवैक्षणः क्रियताम् ओम तथा प्राप्नुवन्तु भवन्तः प्राप्नुवाम अर्चत प्राक्षत प्रियमेधा सवर्चता अर्चन्तु पुत्रकामृतपुरण्णधृष्वर्चता अर्चत प्राक्षत अक्षत अर्पवन्तु गन्धद्वारान्दुरादर्शा नित्यपुष्टाङ्गरीषणीः ईश्वरीनो सर्वभूतानां दामिहोपक्वये श्रियं गन्धाः पान्तु आयनेते परायणे दूर्वा आरोहन्तु पुष्पिणीः रदाष्टकुण्डलीलानि समुद्रस्य प्रभाजिने पुष्पाणि पान्तु सौमङ्गल्यं चास्तु स्वश्रेयसमस्तु प्रजापतिप्रियवागोशान्तिरस्तु यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भाः शुभाः शोभनाः प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा भवद्धर्मज्ञातपुण्यं पुण्याहं वाचदिष्ये वाच्यताम् ॐ भद्रं कर्णे विश्वनुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टवागोंसस्तनोभिः ऋषेम देवहितं यदायुः द्रविनोदा द्रविणसस्त्वरस्य द्रविनोदा सरस्य प्रियं खलु द्रविनोदा वीरवतीं शन्नो द्रविनोदा सते दीर्घमायुः सविता पश्चाताः सविता पुरस्ताः सवितोत्तरात्ताः सविता धरात्ताः सविता नस्वतु सर्वदा आदिं सविता नो रासतां दीर्घमायुः नवो नवो भवति जायमानो नः केतुर्गसामेत्यग्रे भागं देवेभ्यो वृधात्याय प्रचन्द्रमाः स्थिरति दीर्घमायुः आपवन्दन्तु देवसे दीर्घायत्वाय वर्चसे यस्वाहृदा कीर्णामन्यमानो मध्यं मध्यो जोहवीति जातवेदो यशो अस्वासदेः प्रजाभिरग्ने मृतत्वमश्या यस्मै त्वगो सुकृते जातवेदौ लोकमग्ने प्रणवस्योनम् अश्विनकोसपुत्रिणं वीरवन्दं गोमन्तगुणयन्न हृदे स्वस्ति सन्त्वासिंचा मयषा प्रजामायर्थनं च दक्षिणकलशमादाय प्राक्कलशे किञ्चित् किञ्चिदगं निलयति दीर्घमायुरस्तु मनः समाधीयतां समाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु स्वस्तिशिवं कर्मास्तु कर्मसमृद्धिरस्तु पुत्रसमृद्धिरस्तु वेदसमृद्धिरस्तु शास्त्रसमृद्धिरस्तु गृहे धनधान्यसमृद्धिरस्तु इष्टसम्पदस्तु ईशान्यां बहिर्देशे अरिष्टदर्शनमस्तु यत्पापं तत्प्रतिहतमस्तु यच्छ्रेयस्तदस्तु शुक्राङ्गारकबुधबृहस्पति शनीश्चरराहुकेतु सोमसहित आदित्यपुरोगाः सर्वे ग्रहाः प्रियन्ताम् तिथिकरणमुहूर्तजन्मनक्षत्रदिग्देवताः प्रियन्ताम् नैर्देशे व्रतकं सिञ्चेत् शामयन्तु घोराणि शामयन्तु पापानि शामयन्तु कीटयः प्राक्कलशे शुभानि वर्धन्ताम् शिवार्कवः सन्तु शिवावोषधयः सन्तु शिवावनस्पतयः सन्तु अहोरात्रेषु वेश्यानाम् उत्तरे शुभकर्मण्यविघ्नमस्तु उत्तरोत्तरमहरहरभिवृद्धिरस्तु उत्तरोत्तरा शुभा क्रिया सम्पद्यन्ताम् अग्निपुरोगा विश्वे देवाश्च प्रियन्ताम् माहेश्वरी पुरोगा मातरः प्रियन्ताम् इन्द्रपुरोगा मरुद्गणाः प्रियन्ताम् वसिष्ठपुरोगा ऋषिगणाः प्रियन्ताम् श्रीविष्णुपुरोगा सर्वे देवाश्च प्रियन्ताम् आदित्यपुरोगा सर्वे ग्रहाः प्रियन्ताम् दशनिष्ठन्तागस्याचार्या वेदायज्ञा दक्षिणाश्च प्रियन्ताम् ब्रह्मज ब्राह्मणाश्च प्रियन्ताम् ब्रह्म विष्णु महेश्वराश्च प्रियन्ताम् श्रद्धामेधे प्रियेताम् प्रियतां भगवान् नारायणः प्रियतां भगवान् स्वामी महासेनः प्रियतां भगवान् पितामहः सत्या एवा आशिषः सन्तु पुण्याः काला वाच्यन्ताम् उद्गादेव शकुनि सामगायसि ब्रह्मपुत्र एव सवनेशकोससि ऋषे एव वागीश्वरपतिरवीद्या सर्वतो नश्शकुनि भद्रमावद विश्वतो नश्शकुनि पुण्यमावद याज्ञयाजितप्रस्तरवैयाज्ञा पुण्येव लक्ष्मी पुण्यामेव तल्लक्ष्मीं सम्भावयित पुण्यां लक्ष्मीं
संस्कृते यत्पुण्यं नक्षत्रं तत्पट्टुर्वीतोपविशं यदा मे सूर्योदिति अथ नक्षत्रं नयति यावदत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावद्वर्गेतयत्काले स्यात् पुण्याः एव कुरुते ॐ तानि वा एतानि यव नक्षत्राणि यान्येव देव नक्षत्राणि येषु वर्गेतयत्काले स्यात् पुण्याः एव कुरुते ॐ पुण्याहं भवन्तु कुर्वन्तु ॐ पुण्याहं स्वस्तये वायुमपप्रवामहे सोमो स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः आदित्य उदयनीय पथ्याये वेद स्वस्त्या प्रियन्ति पथ्यां स्वस्तिमभ्युद्यन्ति स्वस्त्ये वेद पर्यन्ति स्वस्त्युद्यन्ति स्वस्त्युद्यन्ति स्वस्ति न इन्द्रो बुद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु अष्टो देवावसवस्सोम्यासः दस्रो देवीन्द्राश्रविष्टाः ते यज्ञं वां दरसत्परस्तादु संवत्सरीणमवदतु स्वस्ति అందరూ నమస్కారం చేసుకుని చెప్పండి మహ్యం సహ కుటుంబాయ శుద్ధి కర్మణే వృద్ధి కర్మణే ఆభ్యుదయ కర్మణే మహాజనాను నమస్కుర్వాణాయ ఆశీర్వచనం అపేక్షమానాయ ఆయుష్మతే స్వస్తి భవంతః బ్రువంతు ఓం స్వస్తి భవంతః బ్రువంతు ఆయుష్మతే స్వస్తి ఓం స్వస్తి భవంతు బ్రువంతు ఓం స్వస్తి అధ్యామస్తోమో సర్వ్యామవాచమానో మంత్రమో సర్వదేవోపజాతం యశోనవకం మధుగోష్వందర భూతాంశో అశ్వినో కామమప్రాహ సర్వామృతిముద్రయామితురం వైదేశైవ పరస్తాత్పర్య భవచంద్రోభిర్మధ్యతో క్షరీరవరిష్టాగాయత్ర్యా సర్వతోద్వాదశాహం పరిభూయాతు सर्वामृतिमाध्यमात् सर्वामृतमर्धमादिज एवं वेद अध्यात्महत्येर्नमसोपसद्य मित्रं देवं मित्रतेजन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतञ्जीवेव शरदस्सवीराः त्रीणि वै देवानां वृद्धानि त्रीणि छन्दागो त्रीणि सवनानि त्रय इमे लोकाः अर्ध्यामेव तद्वीर्य एषु लोकेषु प्रतिष्ठति वृद्धिं भवन्तु कुर्वन्तु अर्ध्यतामृद्धिः समृद्धिः मुखसमन्तरशामुद्धरेतु भगवान् वास्तुष्पति प्रीयतां स्वस्ति पुण्याः समृद्धिरस्तु वरुषशत संपूर्णमस्तु ఒకసారి మీ గోత్రం తలుచుకోండమ్మా సర్వేషాం భక్తజనానాం గోత్రాభివృద్ధిరస్తు సర్వేషాం భక్తజనానాం వంశాభివృద్ధిరస్తు శాంతి పుష్టిస్తుష్టిష్టాస్తు శుభమో శుభమస్తు పునరపి గోబ్రాహ్మణేభ్యः శుభం భవతు సర్వసంపదస్తు యథాస్థానం ओम श्रुति गो हव्यामरत श्रुति नाको श्रुतिगो हिमां यद्धरको श्रुतिभ्यः अर्तेन सत्यमृत साप आयच्छित जन्मान श्रुति यत्पावगाः अग्निश्रुति प्रतमश्रुति कविः श्रुतिरोचत आहुतः उदग्ने सतिकस्तव शुक्रा भ्राजन्त एलते तव ज्योतिगुष्यच्छिजः एतोन्विन्द्रमस्तवानां शुद्धो शुद्धेन साम्नाः शुद्धैरुद्धैर्वाः वृद्ध्वांसो शुद्ध आशीर्वाः ममत्तु इंद्रशुद्धो नागहि शुद्धशुद्धाभिरुद्धिः शुद्धो रजन्विधाः रजशुद्धो मवर्धि सौम्यः इंद्रशुद्धो हिनो रजो शुद्धो रत्नानि दासुषे शुद्धो वृत्राणि जिघ्नसे शुद्धो वाचो शिखाससि ब्राह्मणेश्वरदगो हितो येन देवा पवित्रेण आत्मानं भवते सदा येन सहस्रधारेण पावमान्यत्वन्तुमान् राजापत्यं पवित्रमो शुतोऽव्यानगो हिरण्मयो तेन ब्रह्मविदो वयम् ऊतं ब्रह्म पुनीमहे इन्द्रस्तु नीति सहमा पुनातु स्वामस्वस्यावरणसमीक्ष्याः यमो राजा ब्रह्मणाभिपुनातुमां ओषधं व्यापुनातु प्राच्याः दिशदेवा पितरमाथयन्तां दक्षिणायां दिशमासाः पितरमाथयन्तां प्रतीच्याः दिशगृहान् पटवो माथयन्तां प्रतीच्यां दिश्यावोषधयो वनस्पतयो माथयन्तां ऊर्ध्वायाः दिशयज्ञसंवत्सरं यज्ञपदमाथयन्तां एतेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यः श्री लक्ष्मीनारायण महेश्वर आदित्यादि नवग्रह स्वरूपेभ्यः श्री लक्ष्मीनारायण महेश्वर आदित्यादि नवग्रह प्रीत्यर्थं स्वस्ति पुण्याः वाचन मन्त्रजपदक्षिण मानसोत्साह परिवितहिरण्यं तुभ्यमहं संवर्तते नमः ओम वास्तोष्पदे प्रतिजाने यस्मान् सदादेशो अनवीवो भवानः यद्वैमहे प्रतदन्नो जगस्वसन्न चेतद्वपदे शिञ्जतस्पदे वास्तोष्पदे षट्पजा सकमसदा केसक्षीमहे रन्वया कान्तमत्याः आवरक्षेम उदयोगे वरन्नो यूयम्बा तस्मस्तिभे सदा नः अमीवः वास्तोष्पदे विश्वारूपाण्या विशन्न सखा सुषेव गीर्धिनः शुभमो शुभं तस्तीयनन्दारक्ष्यवरिष्ठनेम महद्भूतं वायसं देवतानां
असुलघ्नमिन्द्र सखो समत्सु बृहद्यशो नावमिवारुहेम अम्हों च वाङ्गिर सङ्गयन् सस्वस्त्यात्रेयं मनसा चदार्ष्यं प्रयतमानिशरणं प्रपद्ये स्वस्ति सम्बाधेष्वभजन्नो अस्तु अक्षतान् समर्पयामि शुभमो शुभं शुभमो शुभं शुभमो शुभं वरुणं वास्तुपुरुषं ब्रह्माणं यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च शोभनार्थे क्षेमाय पुनरागमनाय च त्रिराचमेतु त्रिराचमेद्विपरमृत्या सर्वतवस्पृश्याय सभ्यं वाणिं पादो प्रोक्षितशरष्टक्षुभिः नासिके श्रोत्रे पूर्वोक्त एवं गुणविशेषणविशिष्टायां शुभऋतौ श्रीपरमेश्वरमुद्दिश्य श्री श्री परमेश्वर प्रीत्यर्थम संकल्पित श्री सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत हरसिद्धिविनायक स्वामी देवता दिव्य लीला कल्याण महोत्सवाख्यम करिष्यमानः तदंग अस्मिन् विग्रहे सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत हरसिद्धिविनायक स्वामी देवता आवाहन ध्यान आवाहनादि षोडशोपचार पूजां करिष्ये। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्सेदसादनम् अस्मिन् विग्रहे वरसिद्धिविनायकस्वामिनं साङ्गं सविधं सवाहनं सशक्तिवर्गे पुत्रपरिवार समेतम् अस्मिन् विग्रहे वरसिद्धिविनायकस्वामि देवतामावाहयामि स्थापयामि पूजयामि सत्त्वमिमदित पुनः पुनन्तो यत्र धीरा मनसा समग्रता अत्र असकाय सत्यानि जानते भद्रेशाः लक्ष्मीर्निहिताधिवासी वरसिद्धिविनायकस्य वामे सिद्धिलक्ष्मीं सांगं सांगां सायुधां सदाहनां सशक्तिपति पुत्रपरिवार समेताम् अस्मिन् विग्रहे सिद्धिलक्ष्मीम् आवाहयामि स्थापयामि पूजयामि वरसिद्धिविनायकस्य उत्तरे ओम सक्तुमिवदित पुनः पुनन्तो यत्र धीरा मनसा समग्रता अत्रासकाय सख्यानि जानते भद्रेशाः लक्ष्मीर्निहिताधिवासी बुद्धिलक्ष्मीं सांगां सायुधां सदाहनां सशक्तिपति पुत्रपरिवार समेताम् अस्मिन् बिम्बे बुद्धिलक्ष्मीमावाहयामि स्थापयामि पूजयामि असुनीदेव अस्मासुजक्षपुनः प्राणविहनो देहि भोगमो जोगश्रियमसूर्यमुच्चरं तमनोदे हृदयानस्वस्ति अमृतं वै प्राण अमृतमापप्राणानेव यथास्थानमुपपयते सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः प्राणप्रतिष्ठापनसिद्धिरस्तु सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु अथ ध्यानम् ओम विकटोत्कटसुन्दरदन्तिमुखं भुजगेन्द्रसुसर्पगदाभरणम् गजनीलगजेन्द्रगणाधिपतिं प्रणतोऽस्मि विनायकहस्तिमुखम् सुरसुरगणपति सुन्दरकेशं ऋषि गणपति यज्ञसमानम् भव भव गणपति पद्मशरीरं जय जय गणपति दिव्य नमस् गजमुखवक्त्रं गिरिजापुत्रं गुणगणमित्रं गणपतिमिषप्रियम् करधृतपरशं कङ्कणपाणिं कवलितपद्मरुचिम् सुरपतिवन्द्यं सुन्दरनृत्यं सुरमणिमणिमकुटम् प्रणपितदेहं प्रकटिततालं षड्गदितालमिदं तत्तच्छड्गदितालमिदं लम्बोदरवरकुञ्जावरसुतकुङ्कुमवर्णधरम् श्वेतसशृङ्गं मोदकहस्तं प्रीतिसपनसफलम् नयनत्रयवरनागविभूषितनाना गणपतिकम् नयनत्रयवरनागविभूषितनाना गणपतिकं तत्तन्नाना गणपतिकं तत्तन्नाना गणपतिकं वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा
निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा महागणाधिपतये नमः वासिद्धिविनायकस्वामिने नमः ध्यायामि ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादो सभूमिं विश्वतो वृत्वा अत्यतिष्ठत्तशाङ्गुलं सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः आवाहयामि पुरुष एवेदमो सर्वं यद्भूतं यच्च भव्यं उदामतत्वस्येषानः हिरण्येनादरोहति सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः नवरत्नखचित हेमसंहासनार्थे पुष्पं समर्पयामि एतावानस्य महिमा अतो अव्यायागुष्टपुरुषः आदोऽस्य विश्वाभूतानि त्रिपादस्य अमृतं दिवि सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः आदयोः पाद्यौ समर्पयामि त्रिपादोर्ध्वोदय पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामतु शासनार्शने अभि सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः हस्तयोः अर्घ्यं समर्पयामि अस्मात् विराटजायत विराजो अधिपुरुषः सजातो अत्यरिष्टः पश्चात् भवतोपरः सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः शुद्ध आचमनीयो समर्पयामि ओम यत्पुरुषेण हविषा देवायज्ञवतन्वद सन्तो अस्या सीताज्ञं ग्रीष्मयुग्मशरद्धरिः सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः मधुपत्रार्थो शुद्धोदको समर्पयामि स्नपयामि मार्जनं सप्तास्या संवर्धयः त्रिसप्तसमितकृताः देवायज्ञं तन्मानाः अभद्रं पुरुषं वशं श्री सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः शुद्धोदकस्नानो समर्पयामि स्नानानन्तरं शुद्ध आचमनीयो समर्पयामि तैयज्ञमिति वस्त्रं तैयज्ञं बर्हिषि प्रोक्षन्नो पुरुषं चागमकृतः तेन देवायजन्त साध्यार्थयश्रये सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः वस्त्रार्थं पुष्पाक्षतान् समर्पयामि अस्मात् यज्ञात् सर्वभूतः सम्भुतं दोषदाज्यं पशुगुस्तादुष्टक्लेनायव्यानो आरण्यान् ग्राम्याश्रये सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः यज्ञोपवीतार्थं पुष्पाक्षतान् समर्पयामि अस्मात् यज्ञात् सर्वभूतः रजस्सामान्यजग्निरे छन्दागोषजग्निरे तस्मात् यजुस्तस्मादजायत सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः दिव्यपरिमलचन्दनो समर्पयामि तस्मादश्वा अजायन्त एकेशो भयातरः गावो हनग्निरे तस्मात् जाता अजातयः सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायकस्वामिने नमः अलङ्करणार्थं पुष्पं समर्पयामि पुष्पैः पूजयामि अक्षतैः पूजयामि ओम गजाननाय नमः ओम गणाधिपतये नमः ओम शोभाय नमः ओम प्रमुखाय नमः ओम संहिताय नमः ओम कुतये नमः ओम ज्ञानदीपाय नमः ओम सुखंधये नमः ओम सदाध्यक्षाय नमः ओम सदापतिये नमः ओम महागणपतये नमः ओम मान्याय नमः ओम भान्याय नमः ओम प्रणात्काय नमः ओम प्राणाय नमः ओम पुरुषाय नमः ओम पुष्णे नमः ओम पुष्करणे नमः ओम पुण्यकृते नमः ओम अग्रगण्याय नमः ओम अग्रपूज्याय नमः ओम अग्रगामिने नमः ओम मंत्रकृते नमः ओम चामीकर प्रभाय नमः ओम सर्वस्मै नमः ओम सर्ववास्याय नमः ओम सर्वकर्त्रे नमः ओम सर्वनेत्रे नमः ओम सर्वसिद्धिप्रदाय नमः ओम सर्वसिद्धाय नमः ओम सर्वपुण्याय नमः ओम महाकालाय नमः ओम महाबलाय नमः ओम हेरंबाय नमः ओम लंबजघराय नमः ओम हस्वग्रीवाय नमः ओम महोदराय नमः ओम मदोत्कराय नमः ओम महावीराय नमः ओम मंत्रणे नमः ओम मंगलदाय नमः ओम प्रथमाचार्याय नमः ओम प्राज्ञाय नमः ओम मोदकाय नमः ओम प्रमोदाय नमः ओम मोदकप्रियाय नमः ओम धृतिमते नमः ओम मतिमते नमः ओम कामने नमः ओम कपित्थफलप्रियाय नमः ओम ब्रह्मचारिणे नमः ओम ब्रह्मरूपिणे नमः ओम ब्रह्मविदे नमः ओम ब्रह्मवन्दिताय नमः ओम विष्णवे नमः ओम विष्णुप्रियाय नमः ओम भक्तजीविताय नमः ओम जितवन्महाय नमः ओम ईश्वर्याय नमः ओम गुहा ज्ञानसे नमः ओम सिद्धदेवताय नमः ओम विघ्नकर्त्रे नमः ओम विघ्नहर्त्रे नमः ओम विश्वनेत्रे नमः ओम विराजे नमः ओम स्वराजे नमः ओम श्रीपतये नमः ओम वाक्पतये नमः ओम श्रीपतये नमः ओम सुंदराय नमः ओम श्रीवत्सवत्सराय नमः ओम श्रीवशुभप्रियाय नमः ओम श्रीकराय नमः ओम शाश्वताय नमः ओम शुभमंगलाय नमः ओम बलवदाय नमः ओम भक्तहृदये नमः ओम भावगम्याय नमः ओम भवात्मकाय नमः ओम हरे नमः ओम मंगलराय नमः ओम महेशाय नमः ओम सत्यधर्मिणे नमः ओम सदाधराय नमः ओम सत्याय नमः ओम सत्यपराक्रमाय नमः ओम शुभांगाय नमः ओम शुभरदन्ताय नमः ओम शुभदाय नमः ओम शुभविग्रहाय नमः ओम पंचपात्रगणाशने नमः
वज्राय नमः वल्लभाय नमः वरदाय कुंजराय नमः सुधाकरहस्ताय नमः सुधाकरगणाधिपतये नमः पंचहस्ताय नमः प्रथमेशाय नमः पुरातनाय नमः श्री वरसिद्धि विनायक स्वामिने नमः। अथ सिद्धिलक्ष्मी अष्टोत्तरम्। ओम सदानंद भवानंद सात्मे नमः। गणप्रियाय नमः। संयोग स्वानंद ब्रह्मज्ञे नमः। संयगोपिने नमः। सौंदर्याय नमः। महासिद्धे नमः। महेश्वरी नमः। वज्रमाणिक्य मकुट कटक विभूषणाय नमः। कस्तूर दरगोद्भासनाय नमः। पंच पद्मलोचनाय नमः। शरच्चाम्बे पुष्पाभनासिकाय नमः। मृडभासनाय नमः। सत्कंद असत्कंचन तारकंक जगनाय नमः। लोकवंदिताय नमः। मनोरथ प्रणसंगाशकबोलाय नमः। मानसदाय नमः। ताम्बूलपुरकृष्णाय नमः। विघ्ननाशनाय नमः। सुभक्पदाय जनाय नमः। रत्न दायिन्ये नमः। कंबूवृत्त समच्छाय गंधनाय नमः। करुणारिकाय नमः। मुक्ताभाय नमः। दिव्यावसनाय नमः। रत्न कल्हार मालिकाय नमः। गणेशबद्ध मांगल्याय नमः। मंगलाय नमः। मंगलप्रदाय नमः। वरदाभयस्ताब्जाय नमः। ओम भवबंध मोचनाय नमः। सुवर्ण कुंभ युग्म सुखदाय नमः। सिद्धसेविताय नमः। ब्रह्मनिलंबाय नमः। ओम जगसच्च घनाय नमः। जगदीश्वर्यै नमः। सौभाग्याय शृंगार मध्यमाय नमः। सिद्धिलक्ष्मी देव्यै नमः। नानाविध परिमल पत्र पुष्पाणि समर्पयामि। सिद्धिलक्ष्मी अष्टोत्तरम्। ओम मूलाग्नि समुद्भवाय नमः। ओम मूलज्ञान विनाशनाय नमः। निरूपाधि महामायाय नमः। शारदाय नमः। प्रणवात्मिकाय नमः। सुषुम्नमुख्य मध्यस्थाय नमः। चिन्मये नमः। नादरूपिण्ये नमः। नागाधिकाय नमः। ब्रह्मविद्याय नमः। मूलविद्याय नमः। परात्पराय नमः। सकामदाय नमः। मध्यस्थाय नमः। मूलरूपिण्ये नमः। मूलाधारस्थ गणपद दक्षिणांक निवासन्ये नमः। विष्णुधाराय नमः। ब्रह्मरूपिण्ये नमः। निराधाराय नमः। ओम निरामयाय नमः। सर्वाधाराय नमः। सर्वसाक्षीभूताय नमः। ब्रह्ममूलाय नमः। सदाश्रयाय नमः। विवेकालभ्य वेदांत गोचराय नमः। मारणातिकाय नमः। स्वानंद योग संलभ्याय नमः। निदिध्यास स्वरूपिण्ये नमः। श्री बुद्धिलक्ष्मी देवी नमः। नानाविध परिमल पत्र पुष्पाणि समर्पयामि। धूपम् ओम यत्पुरुषं यदधुः अतिधाव्य कल्पयन् मुखं यमस्य गो बाहो तापूर्वपादामुच्यते। श्री सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक स्वामिने नमः। श्री सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक स्वामिने नमः। हरिमल धूपमाघ्राणापयामि। ओम ब्राह्मणोऽस्य भवमासीत् बाहुना जन्यकृतः पूर्वोदस्य वैश्यः अध्यागोषु रुद्रोदायित। श्री सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक स्वामिने नमः। साक्षात् दीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयो समर्पयामि। नैवेद्यो ओम प्रभो स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यवर्तेन प्रपञ्चामि अमृतमस्तुलतमस्तरणोऽसि। सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक स्वामिने नमः। ओम चन्द्रमनोमनसोजातः चक्षुः सूर्यो अदाजितामभादन्द्रष्टाग्निष्टा प्राणात्वाजलजायिता। सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक स्वामिने नमः। अवसरार्थम् अमृतं निवेदयामि। ओम प्राणाय स्वाहा। ओम अपानाय स्वाहा। ओम यानाय स्वाहा। ओम उदानाय स्वाहा। ओम समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृताभिधानमसि उत्तराकोशं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। शुद्ध आचमनीयं समर्पयामि। नाभ्या आसीत् ताम्बूलं। नाभ्या आसीत् अन्तरिक्षो विष्णोद्यो समवर्तता। अभ्यां भूमरतिश्रोत्र आगोमः लोकागोमकल्पयन्। सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक स्वामिने नमः। ताम्बूलं समर्पयामि। ताम्बूलश्रवणानन्तरं शुद्ध आचमनीयं समर्पयामि। मङ्गलनीराजनम् ओम वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसत्सुपारे सर्वाणि रूपाणि निशित्य धीरः नामानि कृत्वाभिवदनुजदास्ते। बुद्धिलक्ष्मी समेत वरसिद्धि विनायक स्वामिने नमः। आनन्दकर्पूर दिव्यमङ्गलनीराजनं दर्शयामि। नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि। नमस्करोमि। गजानन भगवान् की जय। ओम एकदन्तं चतुरहस्तं पाशमं कुशधारिणं
रथंजवरकोहस्ते विभ्राणं मूषिकध्वजं रक्तं लम्बोदरंशोत्पकर्णको रक्तवासिसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमक्षितम् आविर्भूतं च सृष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय कदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायक स्वामिने नमः वेदोक्तदिव्य सुवर्णमन्त्र पुष्पाञ्जलिं समर्पयामि पदे पदे सर्वतमोदिवृन्दानं पदे पदे सर्वशुभप्रदायकं प्रदक्षिणं भक्तिजितेन चेतसा करोमि महागणपति रक्षरक्षम महागणपतये नमः वरसिद्धिविनायक स्वामिने नमः भावनया प्रदक्षिण नमस्कारं समर्पयामि छत्रचामरादि सर्वोपचार पूजां समर्पयामि यस्य स्मृत्या च नामोक्य तव पूजा क्रियादिषु योन सम्पूर्णरायाग सत्य वन्दे गणाधिपम् अन्तहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत्पूजितं मयादेव परिपूर्णं तदस्तुते अनेन सङ्कल्पित वरसिद्धिविनायक स्वामी देवता दिव्यलीला कल्याण महोत्सवाङ्गत्वेन सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायक स्वामी देवता ध्यानावाहनादि षोडशोपचार पूजया च भगवान् सर्वात्मकः एतत्फलं सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायक स्वामी देवता अर्पणमस्तु त्रिलाक्षमेतु द्विपरिमृज्य सकृतवस्पृश्य यत्सव्यं पाणिं पादौ प्रोक्षदिशदष्टचक्षुषि नासिके श्रोत्रे पूर्वोक्त एवं विशेषणविशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं सर्वज्ञानन्दरु మీ గోత్రనామాలు మీ కుటుంబ సభ్యుల పేర్లు స్మరించుకున్నామా శ్రీమాన్ గోత్రః నామధేయః ధర్మపత్ని సమేతః శ్రీమదః గోత్రస్య నామధేయస్య ధర్మపత్ని సమేతస్య సహ కుటుంబస్య సబాంధవస్య సపరివారకస్య श्री सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायक स्वामी देवता संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम लक्ष्मी गणपति उमा महेश्वर दासांजनेय स्वामी देवालये संकल्पित वरसिद्धिविनायक स्वामी देवता दिव्य नवरात्र दीक्षा महोत्सव संपूर्णता सात्पुण्यता सिद्ध्यर्थम सकलविध उपद्रव शांति द्वारा सकल मंगलाचार प्राप्त्यर्थम सर्वाभीष्ट फल सिद्ध्यर्थम संकल्पित लोक कल्याणार्थम सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायक स्वामी देवता दिव्य लीला कल्याण महोत्सवाख्यं कर्म करिष्ये तदंगवरान् प्रेषयिष्ये या स्वामी प्रसाद श्री तेरु द्वारा सुहृदस्तमवेदान् मन्त्रवतो वरान् प्रहिदयातु लोक कल्याणार्थम वरसिद्धिविनायक देवता कल्याणार्थम मदर्थम पुरुणीध्वम लोक कल्याणार्थम वरसिद्धिविनायक स्वामी देवता दिव्य लीला कल्याण महोत्सवार्थम वरम पुरुणीध्वम लोक कल्याणार्थम वरसिद्धिविनायक स्वामी देवता दिव्य लीला कल्याण महोत्सवार्थम वरम पुरुणीध्वम वरसिद्धिविनायक स्वामी देवता दिव्य लीला कल्याण महोत्सवार्थम वरम पुरुणीध्वम सुहृदस्तमवेदान् मन्त्रवतो वरान् प्रहिदयातु इति ततो वरान् प्रेषयति तानादितो द्वाभ्याम् अभिमन्त्रयेत ओम प्रसुप्तन्ताधिकसानस्य सक्षणि वरेभिर्वराको अभिषुप्रसीदत अस्माकमिन्द्र उभयं जुजोषति यत्सौम्यस्यान्धसो बुबोधति अनुक्षराजमस्सन्दुबन्धायेभिः सखायो यन्ति नोपदेयम् समर्यमा सम्भवो नोमिनीयात् सञ्जास्पद्यगो सुजममस्तु देवाः अनुहवमि शाकुलमन्त्रैस्ते कन्यादाकारं गत्वा ब्रुवते अनुहवं परिहवं परिच्छवं दुस्वप्नं दुरुदितं तद्विषभ्यो दिशाम्यहम् अनुभूतं परिभूतकोशकुलीर्यतशाकुलं मृगस्य सुतमक्षणया तद्विषभ्यो दिशाम्यहम् आरात्ते अग्निरस्त्वारात्मनसुरस्तुते विवाते त्वाभिवर्षतु स्वस्तिनेस्तु वनस्पते स्वस्तिनेस्तु वनस्पते नमः शकृत्सवे रुद्राय नमो रुद्राय शकृत्सवे गोष्ठमसि नमस्ते अस्तु मामाहि गोसेः शिखसिरसि वज्रो नमस्ते अस्तु मामाहि गोसेः उद्गातेव शकुने सामगायसि ब्रह्मपुत्र इव समनेषु शकोससि स्वस्ति नः शकुने अस्तु प्रतिनः सुमना भव विवाहागारमेत्य पादौ प्रक्षाल्य
विवाहागारमेत्य पादो प्रक्षाल्य आचम्य केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः श्रीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः नरद्धाय नमः अधोक्षजाय नमः नरसिंहाय नमः क्षीणाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः क्षीరం తీసుకోండి మా నమస్కారం చేసుకోండి స్వామివారి ప్రవరణ చెప్తాను చక్కగా వినండి ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు సత్యోజాత వామదేవ అఘోర తత్పురుష ఈశాన పంచాదశేయ ప్రవరాన్విత పరశివ గోత్రోద్భవస్యాం పరశివ శర్మణో నప్త్రే చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు సత్యోజాత వామదేవ అఘోర తత్పురుష పంచాదశేయ ప్రవరాన్విత పరశివ గోత్రోద్భవస్యాం సదాశివ శర్మణః పౌత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు సత్యోజాత వామదేవ అఘోర తత్పురుష పంచాదశేయ ప్రవరాన్విత పరశివ గోత్రోద్భవస్యాం ఈశ్వర శర్మణః పుత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు సత్యోజాత వామదేవ అఘోర తత్పురుష ఈశాన పంచాదశేయ ప్రవరాన్విత పరశివ గోత్రోద్భవాయ त्रिभुवनाधीश्वराय सकल लोक विग्रहत्राय श्री वरसिद्धि विनायक स्वामिने वराय चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु त्रिभुवनेश्वर स्वरूपाय प्रवरान्वित त्रिकूट हिमाचल मैनाकाचल त्रिपुरुषान्वित अचल गोत्रोद्भवस्यां त्रिकूटाचल शर्मणो नप्त्रे चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु त्रिकूट हिमाचल मैनाकाचल त्रिपुरुषान्वित अचल गोत्रोद्भवस्यां हिमाचल शर्मणः पौत्रीं चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु त्रिकूट हिमाचल मैनाकाचल त्रिपुरुषान्वित अचल गोत्रोद्भवस्यां ऐनाकाचल शर्मणः पुत्रीं चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु त्रिकूट हिमाचल मैनाकाचल त्रिपुरुषान्वित अचल गोत्रोद्भवां साक्षात् महालक्ष्मी स्वरूपिणीं श्री सिद्धिलक्ष्मीं बुद्धिलक्ष्मीनाम्नीं कन्यां స్వామివారి యొక్క ప్రవర స్వామివారి యొక్క గోత్రం ఏమిటయ్యా అంటే పరశివ గోత్రము. స్వామివారి యొక్క ముత్తాత గారి పేరు పరశివ శర్మ, ఆయన యొక్క తండ్రి గారి ఆయన యొక్క తాతగారి పేరు సదాశివ శర్మ, ఆయన యొక్క నాన్నగారి పేరు ఈశ్వర శర్మ. అటువంటి పరశివ గోత్రంలో పుట్టినటువంటి ఈ యొక్క వరసిద్ధి వినాయక స్వామి వారిని త్రికూట హిమాచల మీనాకాచల పురుషులైనటువంటి ఆ యొక్క ఆయన అమ్మవారి యొక్క ముత్తాత గారు తాతగారు నాన్నగారు వంశంలో పుట్టినటువంటి అచల గోత్రంలోని వారి యొక్క అమ్మవారి యొక్క ముత్తాత గారి పేరు త్రికూటాచల పర్వతము, ఆయన అమ్మవారి యొక్క తాతగారి పేరు హిమాచల పర్వతము, అమ్మవారి యొక్క నాన్నగారి పేరు మైనాకాచల పర్వతము. ఈ యొక్క గోత్రంలో అచల గోత్రంలో పుట్టినటువంటి ఈ యొక్క సిద్ధిలక్ష్మి బుద్ధిలక్ష్మి అమ్మవారికి ఈ రోజు మన యొక్క దేవాలయంలో వివాహం జరగడానికి సంకల్పిస్తూ వారి యొక్క గోత్ర పవరులు ఉచ్చరించాం. నమస్కారం తీసుకోండి. ధర్మ ప్రజా లోక కళ్యాణార్థం సంపత్త్యర్థం వృణీమహే వృణీత్వం వృణీత్వం పూర్వోక్త ఏవంగణ విశేషణ విశిష్టాయాం శుభృతో శ్రీ పరమేశ్వర ఉద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం సిద్ధిలక్ష్మి బుద్ధిలక్ష్మి సమేత వరసిద్ధి వినాయక స్వామి దేవతా నిత్యలీలా కళ్యాణ మహోత్సవాఖ్యం కర్మ కరిష్యమాణః కదంగ ఆదో రక్షార్థో రక్షాబంధన యజ్ఞోపవీత ధారణం కరిష్యమాణః కదంగ రక్షార్థో రక్షాబంధన యజ్ఞోపవీత దేవతా పూజాం కరిష్యే. ओम नमो अस्तसर्पेभ्यो ये के च पृथिवी नमो ये अंतरिक्षे ये दिव्येभ्यः सर्वेभ्यो नमः ब्रह्मदेवानां पदवीकवीनां सर्वविप्राणां महिषामृगानां श्रीनां वृद्धरा नागस्वति धर्मना नागोसाप पवित्रमक्ये ग्रेभन्नो अस्मिन् रक्षाबन्धन यज्ञोपवीतेषु ब्रह्माणमावाहयामि स्थापयामि पूजयामि असुती देवान् अस्मासु दक्ष पुनः प्राणविहनो देहि भोगं
ज्योतिष्येमसूर्यमचरन् तममते हृदयान स्वस्ति अमृतं वै प्राणामृतमाप प्राणाने वैधास्थानमपयते रक्षाबन्धन यज्ञोपवीताधिष्ठान देवताभ्यो नमः। प्राण प्रतिष्ठापन सिद्धिरस्तु। स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु। रक्षाबन्धन यज्ञोपवीताधिष्ठान देवताभ्यो नमः। लं पृथिवी तत्त्वात्मने गन्धं परिकल्पयामि नमः। गन्धं परिकल्पयामि नमः। हम आकाशतत्त्वात्मने पुष्पं परिकल्पयामि नमः। यं वायुतत्त्वात्मने धूपं परिकल्पयामि नमः। तेजस्तत्त्वात्मने दीपं परिकल्पयामि नमः। वं अमृततत्त्वात्मने अमृतोपहारनिवेदनम्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं वर्तेन परिषिञ्चामि अमृतमस्तु मृतोपस्तरणमसि। रक्षाबन्धन यज्ञोपवीताधिष्ठान देवताभ्यो नमः। अमृतं निवेदयामि। ओम प्राणाय स्वाहा ओम वाणाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृतार्थामसि उत्तराभूषणं समर्पयामि। हस्तो पादौ प्रक्षालयामि। शुद्धाचमनीयं समर्पयामि। सं सर्वतत्त्वात्मने रक्षाबन्धन यज्ञोपवीताधिष्ठान देवताभ्यो नमः। ताम्बूलानि सर्वोपचार पूजां समर्पयामि। हरिद्रा कुङ्कुम विलेपनं समर्पयामि। ओम विश्वेत्ताते सवनेश प्रवाच्याय चकर्धमभवन्निन्द्र संवते आरावतयत्पुर संवृतं वस्ववार। మా స్వామివారికి యజ్ఞోపవీత ధారణ జరుగుతుంది. నమస్కారం చేసుకోండమ్మా. గజానన భగవానుకి జై. చప్పట్లు కొట్టండి. స్వామివారికి చేస్తున్నారు. శుభ ముహూర్తో అస్తు.
काले सूर्याय नमानां ग्रहाणामत्यन्तानुकूल्य फलसिद्धिरस्तु पूर्वोक्त एवं गण विशेषण विशिष्टायां शुभतिथौ श्री लक्ष्मी समेत वरसिद्धि विनायक स्वामी देवता महोत्सव अंगत्वेन सालंकृत सहिरण्य उदक लोक कल्याणार्थं नमः तदंग स्वामिनं मधुपर्केन सुवर्णेन पूजयिष्ये उदकग्रं कूर्चं प्रयच्छति यत्रास्मा अपचितिं कुर्वन्ति तत्कूर्चोपविशति यथा पुरस्ताद् राष्ट्रभृतस्याचार्या सन्धीमा त्वद्योषो राष्ट्रभृतस्याचार्या सन्धीमा त्वद्योषो आपप्पाद्या इति दाता प्राह दाता आपप्पाद्याः ओम आपप्पादामनेतनेर्दिशन्तं नाशयन्तु मे अस्मिन् कुले ब्रह्मवर्चस्य सानि दक्षिणं पादं पूर्वं ब्राह्मणाय प्रयच्छेत् नमोऽस्मन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः शरणं पवित्रं विदतं पुराणं क्षीरन्दवरवणि येन भूतस्करति दुष्कृतानि तेन पवित्रेण शुद्धेन भूता अतिपाप्मानमरातिन्दरेण जय बोलो गजानन भगवान की दाताकूर्चाभ्यां परिकृत्या मृण्मयेन अर्हणीया आप इति प्राह अर्हणीया आपः वरौत्तरयाभिमन्त्र्या स्वामिवारिका पदार्थं చూపిస్తూ చెప్పండి మధుపర్కో మధుపర్కో మధుపర్కః ఓం త్రయే విద్యాయే యశో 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 బ్రహ్మణో దీప్తిరసి తమ్మా ప్రియం ప్రజానాం కుర్వధిపతిం వశోనాం యజభ్యామవ ఆచామతి పురస్తాదుపరిష్టాచ్చ अमृतोपस्तरणमसि इत्यपपीत्वा उत्तरया त्रिप्राश्य ओम यन्मधुनामधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनामधव्येन परमेन नाद्येन वीर्येन परमो नादो मधव्योसानि सगर्मन्त्रेण द्विस्तूष्णी अमृतापिठानमसि अमृतापिठानमसि इत्यपपीत्वा द्विराचम्य शेषमनुगम्याय प्रयच्छेत् प्रतिगृह्येव राजा स्थपतकला पुरोहिताय गौरिदिघां प्राह यद्यत्स्वजेदुपागो शोत्तराञ्च भित्वा यज्ञो वर्धताय यज्ञस्य वृद्धिमम वर्धापतिरस्य पतिर्मा कुर्वपतिदोहम् मनुष्येश भूया संगौद्धेन भव्या माता रुद्रानां वसूनागुस्वस दित्यानां अमृतस्य नाभि प्रणवोचन् चिकितुषेतनाय यमागामनागामनिर्वदिष्टा विपतूतकन्द्रनान्यत्तु ओम सृजत अन्नं प्रोक्तमपागो शूद्रैरभिमन्त्र्या बिయ్యం తీసుకుని స్వామివారికి అన్నం ఇచ్చాడు అక్కడ బియ్యం స్వామివారికి చూపించాడు చెప్పండి భూతం साविराग तन्माक्षायी तस्य देशीया तन्म ऊर्जन्धाः ओम कल्पयत वरं वस्त्रादिभिर्यथार्हं पूजयेत् अंतमोहसर्गाः अवाचरतमृतानि विश्वतेन मित्रावरुणा सदेहे लक्ष्मी गणपति उमा महेश्वर दासांजनेय स्वामी देवालयं तरुपुन वरसिद्धि विनायक स्वामी देवता दिव्य लीला कल्याण महोत्सव मंదు स्वामी वारिकी नमस्करिस्तూ ఇస్తున్నటువంటి భూతనమభిపక్కద్వయం
सुमंगलीरियं वधूरिमागो समेत पश्यता सौभाग्यमस्ये दत्वायाः संविपरीतनः ब्रह्मश्री वेदमूर्తులైనటువంటి ద్రోణరాజు సత్యగోపాల శర్మ గారి మొదలు వరసిద్ధి వినాయక స్వామి దేవత దివ్యలీలా కళ్యాణ సిద్ధిలక్ష్మి బుద్ధిలక్ష్మి సమేత వరసిద్ధి వినాయక స్వామి దేవత దివ్యలీలా కళ్యాణ మహోత్సవంలో భాగంగా స్వామివారికి నమస్కరిస్తూ సమర్పిస్తున్నటువంటి నూతన మధువర్గద్వయంబులు హిరణ్య రూపస్థ హిరణ్య సముద్రగపాంగపాంచే హిరణ్యవర్ణ హిరణ్యజాపరియోనే రిషభ్యా హిరణ్యదాత సత్యం నమస్మై. అందరూ చెప్పండి మా పూర్వోక్త ఏవం గుణ విశేషణ విశిష్టాయ శుభతిథౌ శ్రీ పరమేశ్వర ప్రీత్యర్థం సిద్ధిలక్ష్మి బుద్ధిలక్ష్మి సమేత ఫలసిద్ధి వినాయక స్వామి దేవత దివ్యలీల కళ్యాణ మహోత్సవ అంగత్వేన లోక కళ్యాణార్థం సాలంకృత సహిరణ్యోదక కన్యాదానం కరిష్యే. కన్యాదాన అంగత్వేన మహాసంకల్ప మంత్ర పఠనం కరిష్యే. నమస్కారం చేస్తూ స్వామివారికి నమస్కరిస్తూ చెప్పేటువంటి మహాసంకల్పాన్ని వింటూ కలశం పట్టుకో. ओम अस्य श्रीमद्भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भयमानस्य महाजलोहमध्ये परिभ्रममाणानामनेककोटिब्रह्माण्डानामेकतमे व्यक्ताव्यक्त महदहङ्कारपृथिव्यापस्तेजो वायुराकाशाद्यावरणीरामृतेऽस्मिन्महति ब्रह्माण्डखण्डयोर्मध्ये सकलधिष्ठात्रादिवराहनोष्ट्राङ्गुणमृणालस्य जगन्मूलाधारा शक्ति कूर्मानन्ताद्यैरावत पुण्डरीकवामनभूताञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाभ्याष्टदिग्गजोपरि प्रतिष्ठितस्य अतल वितल सुतल तलातल रसातल महातल पातालादि सप्तलोकानामपरितले भूलोक भुवर्लोक सुवर्लोक महर्लोक जनलोक तपोलोक सत्यलोकानामधो भागे चक्रवालशैलवलय मध्ये भक्तिन्यां महानागायमान फलिराजराजशेखस्य सहस्रफना मणिमण्डलमण्डिते इन्द्राग्रियमनिरुद्धिवर्णवायव्यकुबेरेशानाद्यष्टदिक्पालकपालिते लोकालोकाचलवलयुते वलयाकारलवनेक्षुसुरासर्गद्धक्षेरशुद्धजलार्णवे विराजिते जम्बूप्लक्षशालमलिघुषक्रौञ्जशाकपुष्कराक्षे सप्तभिर्दीपे मतन्तहिरण्यशृङ्गमालिरत्युष्यन्धाजमहानगैस्तमधिष्ठिते महासरोवहाकार 50 कोटि विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे मेरोर् दक्षिण पार्श्वे मलयादुत्तरे कर्मभूमौ भारतकिङ्गुरुषहरिदावरगुरभद्राश्मकरमणवन्दहासजित्वदाख्यैति नवखण्डमण्डिते दण्डकचम्पकविन्ध्यविषणैमिषकदलिकमदलिकनहुषगोहदेवदारुकारण्यादि एकादशारण्यादिते इंद्रकशेल ताम्रकभस्त नागसौम्य गान्धर्वचारण भारते नवखण्डान्तिके अंगवङ्गकलिङ्गकाश्मीरकाम्भोजकामरूपसौवीर सौराष्ट्र महाराष्ट्र मगधमालव नेपाल केरल चोल पाञ्चाल बंगाल गौड़ मलयाळ संहळ द्रविड़ द्राविड़ कर्नाटनाट कर्वाट पर्वाट पानाट नाट पाण्ड्य पुलिन्धरान्ध्र होलद शार्नद भोज कुक्कुरु कुरुगान्धार विदर्भ विदेह भाग्वलीक पर्पर केजय कोसर कुंदर किरात शूरसेन सेवन टेंकन कोंकण मगध मद्रावि 56 देश भूमिपाल भाषा विचित्रिते साम्यवन्ति कुरुक्षेत्र गंगा गोदावरी भीमरथी तुंगभद्रा कावेरी चंद्रभागा पंपा यमुना सरस्वती गोमती सर्वन्वती रेणुका मंजुलादि महानदी विलसते अयोध्या पुरुषोत्तम काशी रामेश्वरादि महामुक्ति स्थलयते श्रीशैलस्य वायव्य प्रदेशे देवतनीयं मनुष्य सकल जगत् सृष्टुः परार्थद्वैती विनोद्य ब्रह्मण प्रथम परार्थे 50 दीते
द्वितीय परार्थे 50 द्वितीयवर्षात्मिके प्रथममासे प्रथमपक्षे प्रथमदिवसे अहनि द्वितीययामे तृतीय मुहूर्ते त्रयोदश घटिकायां द्विचत्वारिंशत् घटिकासु तथासु श्वेतवराहकल्पे स्वायंभुव स्वारोदशोत्तमतामसदैव तथाक्षुषवैव स्वतसूर्याग्नि ब्रह्म विष्णु रुद्र दक्षरोच्य भोच्य दर्दशमन्तरा मध्ये सप्तमे वैवस्वतमन्वन्तरे युधिष्ठिर विक्रमार्कशाली वाहन विजयाभरन्दरनागार्जुनकल्कीति षट्शकानां मध्ये तृतीये शालिवाहन शके अष्टाशतयुतसहस्रवर्षातीते नवशते वर्तमान व्यवहारिक चान्द्रमाणेन श्री क्रोधिनाम संवत्सरे दक्षिणायने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे त्रयोदश्यां दुवासरे शुभ नक्षत्र शुभ योग शुभ करण एवं गण विशेषण विशिष्टायां शुभ ऋतु श्री परमेश्वर उद्देश्य श्री परमेश्वर प्रीत्यर्थम श्रीमान गोत्रः गोत्रनाम जपंడి श्रीमान गोत्रः नामधेयः धर्मपत्नी समेतः श्रीमतः गोत्रस्य नामधेयस्य धर्मपत्नी समेतस्य सह कुटुंबस्य समान्तरस्य सवरितानकस्य అందరూ చెప్పండి మామ అనాది అవిద్య వాసనయ అస్మిన్ సంసార చక్రే विविधाभिः कर्मगतिभिः विचित्रासु नानायोनिषु पुनः पुनः अनेकथा चरित्वा केन वा कर्म विशेषेण इदानीं मनुष्यजन्म प्राप्तवतः मम जन्म अभ्यासात् जन्म प्रभृति एतत् क्षणपर्यन्तं मध्ये वर्तिनी काले बाल्य यौवन कौमार वार्धकेषु जाग्रत स्वप्न सुषुप्ति अवस्थासु मनो वाक् काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः रहसि प्रकाशे च मया सह दश पूर्वेषां दश अपरेषां मत् वंशानां सर्वेषां पितॄणां नरकान् उत्तीर्य शाश्वत ब्रह्मलोके नित्यनिवास सिद्ध्यर्थं त्रिगुणीकृत अग्निष्टोम अधिरात्र आप्तोर्याम सांतपन वाजपेय पौंडरीक अश्वमेधादि शतक्रतु पुण्यफल अवाप्त्यर्थं श्री वरसिद्धि विनायक देवता प्रीत्यर्थं लोक कल्याणार्थं कन्यादानं करिष्ये। अनाथारगा निरुवे ओम कन्यां कनक संपन्नां कन्यां कनक संपन्नां कनकाभरणीयुतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोक जिगीषया कन्ये ममाग्रतो भूया कन्ये मे देवि पार्श्वयोः कन्ये मे सर्वतो भूयास्त्वद्दानां मोक्षमाप्नुयात् विश्वम्भरः सर्वभूताः साक्षिण्यः सर्वदेवताः मां कन्यां प्रदास्यामि पितॄणां कारणाय मे कन्यां सालङ्कृतां साध्वीं सुशीलाय सुदेवते प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये। అందరూ చెప్పండి మా కన్యాదానం తుభ్యమహం సంప్రదదే। అమ్మవారి దగ్గర సామూలు పెట్టండి మళ్ళీ చెప్పండి మా కన్యాదానం తుభ్యమహం సంప్రదదే। చెప్పండి ధర్మే చ अर्थे च कामे च लोक कल्याणार्थं त्वयैषा नातिचरितव्या स्वामिनः नातिचरामि मलि धर्मे च अर्थे च कामे च त्वया एषा नातिचरितव्या स्वामिनः नातिचरामि मलि धर्मे च अर्थे च कामे च त्वया एषा नातिचरितव्या स्वामिनः नातिचरामि। आयुष्मद कमलासनस्य यमनियमासन प्राणायाम प्रत्याहार ध्यान धारण समाध्यष्टांग योग निर्वाण
జ్యేష్ఠమాలకల్యమేషం వాయన విశ్వామిత్ర రక్షకాత్యాయన కౌండిన్య గౌతమాంగీరస ఆరాశర వ్యాసమాంగీక భారద్వాజ సనక సనందన సనత్కుమార సనత్ సుజాత జాబాలి కుంభ సంభవ ఫలస్య బలహానిత్య నమోమదంగ గౌసక కశ్యప షడ్డల శాండిల్య పునరశ్వగదల గంధకాత్యేజ విభాండకాది ముఖ్యమనీనాం అరుంధతి లోపాముద్ర అహల్య ద్రౌపది సీతా విరదా రుక్మిణీ సత్యభామ స్వాహ జాంబవతి దమయంత్యాది పుణ్యసతీనాం హరిశ్చంద్ర నమ భృగుత్సపదోరసకరకార్కవీర్యాది షట్చక్రవర్తీనాం రామ శిబిరంది మధుమద్భగేన సగజాంబరీనాం మనసమాటనాం ప్రక్రమ ఖజ్జూరణాదికేన బహుళాశోక కాంచన కదలీ జంబూధాత్రి కేతకీ సంధవానా శ్రద్ధవదలీ పున్నాగదాల హిందాలతమాల మాలత్యాది ముఖ్యధరునాం దుర్గజస్సామధర్మణవేదానాం కావ్య నాటకాలంకార వ్యాకరణ భాష్ట ప్రాభాకర తత్కవేదాంగ శాస్త్రాణాం వజ్రవైఢూర్య గోమేధిక మరకర కౌస్తుభాది ముఖ్యమనీనాం అఖిల జగదానందకస్య అనంతకోటి సూర్య ప్రభాసమేకస్య భగవతో వినాయకస్య అనయోర్దంపత్యోః ఇక్షుక్షీర గుణగుణగోళోచన మంగళ ద్రవ్యాన్ని మంగళకరాణి భవేయుః తిథివార నక్షత్ర నగ్నహోరాద్రేకాండమాంశద్వాదశాంశ త్రిశతంశకానాం నిరంతరమనుకూలా స్వస్తి సర్వే గ్రహాः శుభ ఏకాదశ స్థాన ఫలవరద సుప్రీతా సుముహూర్తా భవంతు ఓం సానో దేవీ సహమాశర్మ యచ్చతు ఆగ్రహాయ సమస్తరో జలప్రస్థానసారే వికస్నాథరామాంచంతు ఆంధ్రద్రాక్షవతే భరతే ధ్రువాదియో ధ్రువాపృథివీ ధ్రువం విశ్వమిదం జగదో ధ్రువాహపూర్ణదా ఇదే ధ్రువో రాజా విశ్రామకే ఇహైవైధిమాన్య కృష్ణः సర్వద ఇదా విశ్రామతి ఇంద్రయ దేహ ధ్రువస్తిష్ఠా ఇహ రాష్ట్రముధారయ అభితమః ఇంద్రయవృద్ధమానిష్ఠ అపహక్షేత్రాన్ని సంచయన్నో ఇంద్రయే నమదీధర్తు ధ్రువధ్రువేణ హర్షः తస్మై దేవాభిర్భవన్ అయం సంబ్రహ్మణస్పతిः ధ్రువం దేవా రాష్ట్రం ధారయతాం ధ్రువం దేవో లోకకాన భగవాన్ ఏతత్ సుముహూర్తకాలే సూర్యాదేవానాం గ్రహాణాం అత్యంతానుకూల్య ఫలసిద్ధిరస్తు. కన్యాదాన నీల పాద ప్రక్షాళన చెప్పండి మా పూర్వోక్త ఏవం గుణ విశేషణ విశిష్టాయ శుభతిథౌ శ్రీ పరమేశ్వర ప్రీత్యర్థం సిద్ధిలక్ష్మి బుద్ధిలక్ష్మి సమేత పరసిద్ధి వినాయక దేవత దివ్యలీల కళ్యాణ మహోత్సవ అంగత్వేన మాంగళ్య ఉద్దిశ్య మాంగళ్య గౌరీ దేవత ప్రీత్యర్థం మాంగళ్య గౌరీ పూజా కరిష్యే. ఓం గౌరీ మాయ సవిరాక్షత్యేకపదే ద్విపదే సాదృష్పదే అష్టాపదే నవపదే భూషే సహస్రాక్షరాపరమేద్య వన్న మాంగళ్య గౌరీ దేవతాం సాంగాం సాయుధాం సవాహనాం సుశక్తి పతిపుత్ర పరివార సమేతాం మాంగళ్య గౌరీ దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. असो ये देवतास्मान् जक्षुप्तन प्राणिनो देवोनो ज्योतिषेण सूर्यमक्षरं तमो देवदया स्वस्ति अमनन्दे प्राणां नाम प्राणादे प्रधास्थान भवते आंगल्य गौरी नमः प्राण प्रतिष्ठा प्रसिद्धिरस्तु स्थिरो भव अरगो भव सुखो भव सुप्रसन्नो भव यावत् पूजान्तं स्थिरं कुर्वन्तु अथध्यानं ह्रींकारा सनकथिता नवशिखां सौ ह्रींकरां बिभ्रतीं नेत्रोज्ज्वलां वंदे पुस्तकपाशमं कुशधरां गौरीं त्रिपुरापरां श्रीचक्र संचारिणीं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते. श्री मांगल्य गौरी नमः ध्यायामि. आंगो हिरण्यवर्णाभरणीं सुवर्णदस्तुजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आवाहयामि. ताम् आवह जातवेदो लक्ष्मीं नवगामिनीं यस्यां हिरण्यं यज्ञामश्वं पुरुषाः नवरत्न हरिदेह प्रसन्नादनार्थे पुष्पं समर्पयामि. श्रियं देवी महोत्सवे श्रीर्मा देवी दिशा आयोः भाग्यो समर्पयामि. तां सोऽस्मितां हिरण्यप्राकारां ज्वलन्तीं दत्तां दर्पयन्ति पद्मे स्थितां पद्मवर्णां नाम योपये श्रियं
आंगल्यगौरी नमः हस्तयोरध्वं समर्पयामि चन्द्राप्रभासां शुभाज्वलं दीप्सयलोके देवदुष्टावधानं तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे लक्ष्मीनामनामणे आंगल्यगौरी नमः मुखे शुद्ध आत्मनीयं समर्पयामि आदित्यवकेरपस्मभिनाथोमनस्पतिस्तव वृक्षोपरिलः तस्य फलादितवतारदन्तमायान्तरायाश्वाक्या लक्ष्मीः आंगल्यगौरी नमः मुखपक्रान्तो शुद्धोदकं समर्पयामि स्नपयामि उपेतुमां देवसखकीर्तिष्टमरनाथः प्रागद्भूतोऽस्मिराष्ट्रेऽस्मिन्कीर्तिमुत्कृतदानमे आंगल्यगौरी नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि शुद्धिमासामनां ज्येष्ठा लक्ष्मीर्न सजाम्यः अभूतिमसमर्थे सर्वाण्यर्मदेवः आंगल्यगौरी नमः वस्त्रार्थं पुष्पाक्षतां समर्पयामि ओम गन्धद्वारान्तराधृष्टानित्यमुष्टाङ्करीशनीः ईश्वरीको सर्वभूतानां दामिहोपक्वैश्वर्यम् आंगल्यगौरी नमः यज्ञोपवीतार्थं पुष्पं समर्पयामि ओम नमस्ता महाकोटिमार्ग सत्यं श्रीमहि सोनागो रूपमनस्मै श्रीश्वरी दानिशः आंगल्यगौरी नमः विद्यपरिमल चन्दनं समर्पयामि कर्तव्येन प्रजा भूतां विसंभवर्तनां श्रीनिवासरे गुलेवासनं कर्तुमामि आंगल्यगौरी नमः अलंकरणार्थमक्षतां समर्पयामि हरिद्रक्षमयामीदं देवी कल्याणकारिणी सौभाग्यवर्धनं दिव्यं ग्रामे अवल्लभे आंगल्यगौरी नमः हरिद्रं समर्पयामि कुङ्कुमशोभनं दिव्यं सर्वदा मङ्गलप्रदम् अयामीदं महादेव तुभ्यं दास्यामि सुन्दरि आंगल्यगौरी नमः कुङ्कुमं समर्पयामि कुङ्कुमैः पूजयामि ओम चैतन्यार्घ समाराध्या चैतन्य कुसुमप्रिया सतोदिता सदा दुष्टा करुणा दिव्यपाटला दक्षिणाराध्या तरस्मे नमुखाम्बुजा कौलिनी केवलानर्घ्य कैवल्य पददायिनी स्तोत्र प्रिया स्तुतिमती श्रुति संस्कृतमयी भव मनस्विनी मानवती महिषी मंगलाकृति विश्वभागारगद्धात्री विशालाक्षी विरागिनी प्रगल्भा परमोदारा परामोदा मनोमयी योगकेशी विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञ प्रिया पंच प्रेत मंचाधिशालिनी पंचमी पंचभूतेशी पंचसंध्योपचारिणी शाश्वती ईश्वर्या सर्वदा शंभुमोहिनी धरा धरसुधाधन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बंधुकुसुम प्रख्या बाला लीला विनोदिनी सुमंगली सुभगली सुवेशाढ्या सुवासिनी सुवासिन्यक्षर प्रीता शोभना शुद्धानसा बिंदु दर्पण संतुष्टा पूर्वजा त्रिपुरांबिका दशमुद्रा समाराध्या त्रिपुरा श्री वसंतरी ज्ञान मुद्रा ज्ञान कन्या ज्ञानज्ञेय स्वरूपिणी योनि मुद्रा त्रिखंडेशी त्रिगुणांबा त्रिकोणगा अनघाद्भुत चारित्रा वांछितार्थ प्रदायिनी अभ्यासातिशयज्ञाता षडध्वान्ति करोपिणी अव्याज करुणामूर्ति रज्ञान ध्वान्तदीपिका आबालगोप विदिता सर्वा निर्मध्यशासना श्रीचक्रराज निलया श्रीमत् त्रिपुरसुन्दरी श्रीशिवा शिवशक्ति रूपिणी विलिकाम्बिका श्री मांगल्यगौरी नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि आपस्वजन्ति धूपम् आपस्वजन्तस्तिष्ठानि चिकेतव समेतहे विशदैवे मातरं श्रियं वासयमे कुले मांगल्यगौरी नमः परिमल धूपमाघ्रापयामि ओम आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो नमावः मांगल्यगौरी नमः भावनया दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयो समर्पयामि नैवेद्यो ओम भगवस्वाहा तत्सवितर्वरेण्यं भर्गो देवश्रीभिः धियो यो नः प्रचोदयात् सत्यद्वर्तेन प्रसञ्जामि वरदवस्तुर्गवस्तरमसि मांगल्यगौरी नमः अमृतं निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम यानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा अध्येध्ये पानीय समर्पयामि लोकाभ्यामसेवताभूषणं हस्तोपादो प्रक्षालनं शुद्ध आचमनीयो समर्पयामि नाम्नाः जातवेदो लक्ष्मी प्रभगामिनीं यस्यां हिरण्यं प्रभूतं दादोदास्योश्वाः इंदेय पुरुषाणं मांगल्यगौरी नमः तांबूलो समर्पयामि तांबूल सर्वणानन्तरं शुद्ध आचमनीयो समर्पयामि अंगरानीराजनं ओम कन्याभिकमनीयकान्तिभिरणं स्वस्तिभिराराधिकम् आश्रयमोक्षिकचित्रमन्दिरसत्कर्पूरदीपानिभिः तत्तत्तारमुदङ्गगीतसहितं नृत्यफलाम्भोरुहं मन्त्राराधनपूर्वकं सुनिहितं नीराजनं कृतिराम् मांगल्यगौरी नमः अंगरस्फोरनीराजनं शुद्ध आचमनीयो समर्पयामि नमस्कारामि माता महाराज्ञी की जय कात्यायनाय विद्महे कन्याकुमारी तन्नो दुर्गे प्रचोदयात् सुवर्ण मंत्र पुष्पं समर्पयामि ये आत्म प्रदक्षिणा सर्वभुजा पूजां समर्पयामि यस्य पूज्यानाम देव पूजा केन्द्रोऽयं संपूर्णदायाति सद्यो वन्दे महेश्वरी मंत्रहीन क्रियाहीन भक्तिहीन महेश्वरी पूजितत्वया देवी
परिपूर्णं तदस्तुत्यानेन सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत नवसिद्धिविनायक स्वामी देवता दिव्यलीला कल्याण महोत्सवांगत्वे मांगल्य गौरी देवता भूदेव भगवती सर्वात्मिका एतत्फलं मांगल्य गौरी देवता सुखिता सुप्रसन्ना वरदा भवन्तु। वंदे पुस्तकपाशमं कुशधरां गौरीं त्रिपुरात्परां श्रीचक्र संचारिणीं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते। श्री मांगल्य गौरी नमः ध्यायामि। आंगो हिरण्यवर्णाभरणीं सुवर्णदस्तुजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आवाहयामि। ताम आवह जातवेदो लक्ष्मी नमगामिनीं यस्यां हिरण्यं देयङ्गामश्वं पुरुषाः नवरत्न हरिदे प्रसन्नानार्थे पुष्पं समर्पयामि। श्रियं देवीयोः कुले श्रीर्मा देवीशला आयोः भाग्यो समर्पयामि। कांसो स्फुटां हिरण्यप्राकारां ज्वलन्तीं दत्तां दर्पयन्ति पद्मे स्थितां पद्मवर्णां नाम्योः कुले श्रियं मांगल्य गौरी नमः हस्तजोरध्वं समर्पयामि। चन्द्रां प्रभासां शुभाज्वलन्तीं श्रियलोके देवदुष्टावधानां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे लक्ष्मीनामनामणे मांगल्य गौरी नमः मुखे शुद्ध आत्मनीयं समर्पयामि। आदित्यवर्णेरस्मभिनात्मनस्पतिस्तव वृक्षोत्तरविवः तस्य फलानिरवतारदन्तमायान्तरायाश्वाक्या लक्ष्मीः मांगल्य गौरी नमः मधुपर्कान्धो शुद्धोदकं समर्पयामि स्नपयामि। उपेतु मां देवसखकीर्तिष्टमरणासः प्रागद्भूतोऽस्मिराष्ट्रेऽस्मिन्कीर्तिमुच्चिरदागमे मांगल्य गौरी नमः शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। शुद्धिमासामनां ज्येष्ठा लक्ष्मीर्न सजाम्यः अभूतिमसमर्थे सर्वाण्यर्मदेवः मांगल्य गौरी नमः वस्त्रार्थं पुष्पाक्षतां समर्पयामि। ओम गन्धद्वारान्तराधृष्टानित्यमुष्टाङ्करीशनीः ईश्वरीको सर्वभूतानां दामिहोपक्वये श्रियं मांगल्य गौरी नमः दिव्यभूतार्थं पुष्पं समर्पयामि। ओम नमस्कृता महाकोटिमागसत्यं श्रीमहि शोनाको रूपमनस्किमहि श्रीश्वरी दानिशः मांगल्य गौरी नमः दिव्यपरिमलगन्धं समर्पयामि। कर्तव्येन प्रजां भूतां विसंभवर्तमां श्रीयम्बाश्रीमे कुलेवासं पद्मानि मांगल्य गौरी नमः अलंकरणार्थं अक्षतां समर्पयामि। हरिद्रक्षमयामीदं देवी कल्याणकारिणी सौभाग्यवर्धनं दिव्यं वल्लभे मांगल्य गौरी नमः हरिद्रं समर्पयामि। कुंकुम शोभनं दिव्यं सर्वदा मङ्गलप्रदम् अयामीदं महादेव तुभ्यं दास्यामि सुन्दरी मांगल्य गौरी नमः कुंकुमं समर्पयामि। कुंकुमैः पूजयामि। ओम चैतन्यार्घ्य समाराध्या चैतन्य कुसुमप्रिया सदोदिता सदा दुष्टा करुणा दिव्यपाटला दक्षिणाराध्या तरस्मे नमुखाम्बुजा कौलिनी केवलानर्घ्य कैवल्य पददायिनी स्तोत्र प्रिया स्तुतिमती श्रुति संस्कृत वैभव मनस्विनी मानवती महिषी मंगलाकृति विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी योगकेशी विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञ प्रिया पंच प्रेत मंचाधिशालिनी पंचमी पंचभूतेशी पंच संध्योपचारिणी शाश्वती ईश्वर्या सर्वदा शंभुमोहिनी धरा धरसुधाजन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बंधूककुसुम प्रख्या बाला लीला विनोदिनी सुमंगली सुभगली सुवेशाढ्या सुवासिनी सुवासिन्यक्षर प्रीता शोभना शुद्धानसा बिंदु दर्पण संतुष्टा पूर्वजा त्रिपुरांबिका दशमुद्रा समाराध्या त्रिपुरा श्री वसंतरी ज्ञान मुद्रा ज्ञान कन्या ज्ञान ज्ञेय स्वरूपिणी योनि मुद्रा त्रिखंडेशी त्रिगुणांबा त्रिगुणगा अनघाद्भुत चारित्रा वांछितार्थ प्रदायिनी अभ्यासातिशयज्ञाता शरद्वाती तरोपिणी अव्याज करुणामूर्ति रज्ञान ध्वान्तदीपिका आबाधगोप विदिता सर्वांगुर्मध्यशासना श्री चक्रराज निलया श्रीमत् त्रिपुरसुंदरी श्री शिवा शिवशक्ति रूपिणी विलिकांबिका श्री मांगल्य गौरी नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि। आपस्त्रजन्ति धूपम् आपस्त्रजन्तस्तिष्ठानि चिकेतव समेतहे विशदेवे मातरं श्रियं वासये कुले मांगल्य गौरी नमः परिमल धूपमाघ्रापयामि। ओम आर्द्रां पुष्करणीं पुष्पितवर्णां मालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो नमः मांगल्य गौरी नमः भावनया दीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयो समर्पयामि। नैवेद्यो ओम भगवस्वाहा तत्सवितुर्वरे यज्ञं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् संध्यद्वर्तेन प्रसञ्जामि वर्गवस्तु वर्गवस्त्रनमसि मांगल्य गौरी नमः
अमृतं निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये पानीय समर्पयामि लोकाभिरामसे उत्तराभूषणं हस्तो बाधो प्रक्षालनं शुद्ध आचमनीयो समर्पयामि नाम्नाः जातवेदो लक्ष्मी प्रभगामनीं यस्यां हिरण्यं प्रभो गन्धादोदास्योश्वान् विन्देयं पुरुषाणहं माङ्गल्यकोटी नमः ताम्बूलो समर्पयामि ताम्बूल सर्वणानन्तरं शुद्ध आचमनीयो समर्पयामि अंगराजनंगों कन्याभिक्षामनीयकांतिभिरणं स्वस्तिभिराराधिकं आश्रयमोक्तिकचित्रमं जगदसत्कर्पूरदीपानिधि तत्तत्तारभुजङ्गगीतसहितं प्रत्यक्फलान् भोरुहं मन्त्राराधनपूर्वकं सुनिहितं नीराजनं कृतिकान् आङ्गलेकोटीय महाङ्करपूर्णीराजनं श्रियामीराजनमन्तरशुद्ध आचमनीयो समर्पयामि नमस्कारं विमाता महाराज्ञी की जय कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् सुवर्ण मंत्र पुष्पं समर्पयामि ये आत्म प्रदक्षिणा सर्वभुजां पूजां समर्पयामि इसके प्रत्याशनाम देव पूजा के जोनियं संपूर्णदायाति सद्यो वन्दे महेश्वरी मंत्रहीन क्रियाहीन भक्तिहीन महेश्वरी पूजितमया देवी परिपूर्णं तदस्तुत्यानेन सिद्धलक्ष्मी बुद्धिलक्ष्मी समेत नवसिद्धिविनायक स्वामी देवता दिव्यलीला कल्याण महोत्सवांगते मांगल्य गौरी देवता भूदेव भगवती सर्वात्मिका एतत् फलं मांगल्य गौरी देवता सुखिता सुप्रसन्ना वरदा भवन्तु చప్పట్లు కొట్టండి ఓం మాంగళ్యం తంతునానేన లోకరక్షణ హేతునా కంఠే బధ్నామి భగే వందే వందే తలంబరాలు తీసుకుంటే కూడా అందరూ చెప్పండి మా ప్రజామే కామః సమృద్ధ్యత అమ్మవారికి అయ్యవారు చూపించి అమ్మవారు అందరి మీద వేసి. ఓం ప్రజామే కామః సమృద్ధ్యత చెప్పండి యజ్ఞో మే కామః సమృద్ధ్యత ఓం యజ్ఞో మే కామః సమృద్ధ్యత మళ్ళీ అశవో మే కామః సమృద్ధ్యత అశవో మే కామః సమృద్ధ్యత
వేస్తారంటే ముందు మల్లెపూలు వేసి దాని మీద అలా వేసి మల్లెపూలు ఇంకా ఉంటే లోపల స్వామి కూడా వచ్చేసి నమస్కారం नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम ओम तत्सर्वम् ओम तत्पुरोर्नमः अंतश्चरति भूतेषु गुहायां विश्वमूर्तिषु मय्यज्ञस्त्वं वषट्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तन्तता परापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरोम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अर्धञ्चवरतो हस्तैर्बिभ्राणं मूषिकध्वजं रक्तोल्लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तकण्ठानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने श्रीवरदमूर्तये नमो नमः हरसिद्धिविनायकस्वामिने नमः तव पादमूलयोः वेदोक्तदिव्यसुवर्ण మంత్రపుష్పాంజలిం సమర్పయామి. అందరూ కూడా కళ్ళు మూసుకుని స్వామి చుట్టూ ప్రదక్షిణ చేసినట్టుగా భావించండి. యాని కాంచ పాపాని జన్మాంతరకృతాని చ హానితాని ప్రణశ్యంతి ప్రదక్షిణ పదే పదే పాపోహం పాపకర్మాహం పాపాయ పాపసంపదః రాహిమాన్ కృపయా దేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారణ్యభావేన రక్ష రక్షగణాధిప హరసిద్ధివినాయక స్వామినే నమః. आत्म प्रदक्षिण नमस्कारान् समर्पयामि. राज्यमाधत्ते यो राजा सम्राज्यो वासो वेद यजते
देवसुवामेतानि हविघोषे भवन्ति एतावन्तो वै देवानागो सभाः त एवास्मै सभान् प्रयच्छन्ति त एवं पुनस्रवन्ते राज्याय देवसो राजा भवति देवदेवस्य अनन्तानन्तभोगो अस्तु अस्ति श्रीदेव स्वस्ति श्रीदेवदेवोत्तमः बहुपराग देवता सार्वभौम बहुपराग अखिलाण्डकोटि ब्रह्माण्डनायक बहुपराग श्रीमदखिललोकाश्चर्यकर सौन्दर्य लीला विलास विभ्रमाविर्भाव हे श्रीमद्दिव्यमङ्गल विग्रह बहुपराग श्री वरसिद्धिविनायक स्वामी देवता दिव्य लीला कल्याण महोत्सवाङ्गत्वेन चतुर्वेद प्रिये चतुर्वेद सेवामवधारय तेषां प्रथमतः पराग्वारे ऋग्वेद प्रिये ऋग्वेद सेवामवधारय ओम अग्निमीले पुरोहितं यज्ञस्य देवमुत्थिजं होतारं रत्नधातामं वन्महान् आसि सूर्यबलादित्यमहान् आसि महस्ते सतो माहिमापानस्य तेऽर्थादेव महान् आसि अक्षूर्यश्रवासा महान् आसि सत्रादेव महान् आसि मह्नादेवानां सूर्यः पुरोहितो विभुज्योतिरताभ्यम् अर्धं च सत्यं चाभीध्यात्तपसोऽभ्याजायत ततो रात्र्याजायत ततः समुद्रो अर्णवः समुद्रादर्नवादधि संवत्सरो आजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्या चन्द्रमसो धातायाथा पूर्वमाकल्पयतु दिवं च पृथिवीं चान्तरिक्षमथो स्वाहा स्वस्ति दक्षिणद्वारे यजुर्वेदप्रिये यजुर्वेदसेवामवधारय ॐ इषयेत्वोर्जेत्वा वायवस्थोपायवस्थदेवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्निया देवभागमूर्धस्वति अयस्वते प्रजापतिरणमेवायक्ष्मामावस्तेन ईशतमाघटकोऽसो रुद्रस्य हेतिः परितो वृणक्तुध्रुवा अस्मिन् गोपकौस्याकपक्वीर्यजमानस्य पशून् पाहि स्वस्ति पश्चिमद्वारे सामवेदप्रिये सामवेदसेवामवधाये गुणानो हव्यतातये विहोता सस्य बलिषि एतत्सामगायन्नास्ते हा ऊहा ऊहा ॐ अहमन्नमहमन्नमहमन्नम् अहमन्नादो अहमन्नादो ओहमन्नादः अहग्गुश्लोकगृदहग्गुश्लोकगृदहग्गुश्लोकगृदु अहमस्मि प्रथमजारुतास्य पूर्वं देवेभ्यो अमृतस्य नाभायि यो मा ददाति स इदेव मामन्नमदन्तमाग्नि अहं विश्वं भुवनमभ्यभवां सुवर्ण उत्तरद्वारे अथर्ववेदप्रिये अथर्ववेदसेवामवधारय शन्नो देवीरभिष्टाय आपो भवन्तु वीतये शय्योरभिस्रावन्तुनः स्वस्ति उपनिषत्प्रिये उपनिषत्सेवामवधारय वेदमनोच्याचार्येण चार्यों देवासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः आचार्याय प्रियं धर्माहुर्य प्रजानन्दं मा व्यवच्छेत्सि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्येन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि स्वस्ति भगवद्गीता सेवामवधारय यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतभवानी धर्मधर्मम स्वस्ति स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षदपर्जन्य पृथिवी स्वस्तिशालिनी
देशो जंशो बहितो ब्राह्मणः सन्तु निर्भयाः अपुत्रा पुत्रिणः सन्तु पुत्रिणः अधनाः सन्तु जीवन्तु शरदां शतम् అందరూ చెప్పండి అధర్మస్య జయోస్తు అధర్మస్య నాశోస్తు ప్రాణిషు సద్భావనాస్తు విశ్వస్య కళ్యాణమస్తు గవాం సంరక్షణమస్తు సంస్కృతస్య అభివృద్ధిరస్తు లోకాః సమస్తాః సుఖినో భవంతు సర్వే జనాః సుఖినో భవంతు సహనా భవతు సహనో భునక్తు సహ వీర్యం కరవావహై तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 वरसिद्धिविनायक स्वामिने नमः चतुर्माक्षावजामि सामराभ्यां विजयां मृत्युर्भयामि गीतोष्णावयामाद्यं घोषयामि यान्दोलिदानारोहयामि स्मानारोहयामि विनानारोहयामि समस्तराजोपचार देवोपचार भक्तिपचार विद्योपचार सर्वोपचार पूजां समर्पयामि यस्य पुण्याशनामोक्ति चपणम मंत्रहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत्पूजितं मया देव परिपूर्णं तदस्तुते अनेन संकल्पित वरसिद्धि विनायक नवरात्र दीक्षा महोत्सव साद्गुण्यता सिद्ध्यर्थं लोक कल्याणार्थं सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धि विनायक देवता दिव्यलीला कल्याण महोत्सवेन भगवान् सर्वात्मकः एतत्फलं सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत देवता अर्पणमस्तु इदत्फलं परमेश्वर अर्पणमस्तु आशीर्वाद नक्षत्र पढ़ुनांदरिकी ओम प्रयातगुत्तमहर्भवति सर्वस्याप्ति सर्वस्येति सर्वमेव तेन आप्नोति सर्वं जयति शतं जीव शरदो वर्धमान नित्यपदिकमो भवति शतमिति शतं दीर्घमायु वरुदयेन वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमीश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुर्ता अग्नेः विश्वविषाणो भृतप्रतीको भृतयो निरेधि विलक्षणादिनं पश्यति प्रजा पशुभिर्निधुनेज्जायते यस्येवं विदुषोऽग्निहोत्रं जुह्वति योऽथेन देवं वेदाम् शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सिद्धिलक्ष्मी बुद्धिलक्ष्मी समेत वरसिद्धिविनायक स्वामी देवता संपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु हरिः ओम तत्सत् అమ్మ ఇప్పుడు స్వామివారి యొక్క కళ్యాణ మహోత్సవంలో భాగంగా ఎవరైనా స్వామివారికి ఏదైనా చదివించదలుచుకుంటే ఆ కట్నకాలు కలిస్తే స్వామివారి యొక్క పేర్లు చెబుతాము. వర్ధమాన సత్యనారాయణ రాధగారి దంపతులు 500 రూపాయలు, సుధీర్ కుమార్ పద్మగారి దంపతులు వస్త్రములు 1500 రూపాయలు, చల్లా కాగదుర్గ గారు 102 రూపాయలు, వర్ధమాన రాధ గారు 500 రూపాయలు, ప్రభాకర్ గుప్త గారు 101 రూపాయలు, గజరాజుల వెంకటేశ్వరులు మరియు జయలక్ష్మి దంపతులు 110 రూపాయలు, చిలుకూరు శాంత గారు 110 రూపాయలు, చిరముత్యాలరావు గారు 102 రూపాయలు, కళింగ గోత్రీకులు సీతామోహన్ రావు లక్ష్మీగారు దంపతులు 101 రూపాయలు, భాస్కర్ గారు మరియు అరుణ దంపతులు 50 గారు 51 రూపాయలు, కృష్ణ గారు 51 రూపాయలు. అమ్మ లైవ్ నిలబడండి అమ్మా. దయచేసి అందరూ తలంబరం పోయారా తీసుకుని వెళ్ళిపోతారంతా. సంజీవ్ కుమార్ శ్రీ గారు 110 రూపాయలు. ఎవరికైతే తలంబరం పోయారో లేదో అందరూ తీర్థం తీసుకోవచ్చు. ఎవరైతే తలంబరం పోయి తెలుసుకున్నారో 2 నిమిషాలు వెయిట్ చేయండి. స్వామి అది అలాగా
మీ ఆవిడ పేరు కూడా చెప్పు పోసి. ఫోటో దిగిన ఆయన ఆయన హ్యాకింగ్ కావాలి ఎవరైతే కళ్యాణాన్ని కట్టారో అమ్మా అయ్యా కూర్చోరైందమ్మా నండూరు మురళీ సుందర్ గారు 50 రూపాయలు, నండూరు శ్రీశైల్ గారు 60 రూపాయలు సమర్పించడం జరిగింది. మా దయచేసి ఎవరైతే కళ్యాణంలో పాల్గొన్నటువంటి దంపతులు పేరు ఇచ్చిన వాళ్ళు ఎవరైతే ఉన్నారో ముందుగా వారు ముందుకు వస్తే వారితోటి తలంపాటు పోయిస్తాము. కొద్ది కొద్దిగా అయ్యి ఇప్పుడుతో ఈ సార్ వాడు కొద్ది కొద్దిగా పోయినా అంటే మనం గత 9 రోజుల నుంచి చేసిన కార్యక్రమాలు రష్యా ప్రేక్షకులకు వినాయక స్వామి వారిని ఆహ్వానించడం, వారికి చేసిన అనంతరం మరి ఈరోజు కళ్యాణం యొక్క చెప్పేసి అనుకోవడానికి ఈ సంవత్సరం ప్రతి సంవత్సరం వినాయకుడిని బాలాజీ ప్రసాద్ గారు ఆయన సమర్పించారు. మరి జి నాగేశ్వరరావు గారు సమర్పిస్తున్నారు. వారి యొక్క శక్తిపరిచి ఈ విధమైనటువంటి అన్నపస్తులు